हरिः ओम्। नमः सर्वेभ्यः। अष्टाध्यायी परिचयः इत्यस्य अद्य एकचत्वारिंशत्तमः पाठः। अस्मिन् वर्गे सुबन्तप्रकरणस्य अध्ययनं प्रारभामहे। तत्र आदौ अद्य सुप्रत्ययानां परिचयं प्राप्नुमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। येनाक्षरसमाम्नयमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अष्टाध्यायी परिचयः इत्यस्य अस्माकं वर्गस्य द्वे प्रयोजने अष्टाध्याय्याः आहत्य षट्शतस्य सूत्राणां व्याख्यासहितम् उदाहरणसहितं च अध्ययनं तथा च अष्टाध्याय्याः प्रथमाध्यायस्य प्रथमपादस्य द्वितीयपादस्य च कण्ठस्थीकरणम्। सन्धिप्रकरणं यावत् सर्वे विषयाः अस्माभिः अधीताः। इदानीमद्य अग्रे गच्छामः। अस्माकं वर्गस्य पञ्चमं प्रकरणं फिफ्त् मोड्यूल् सुबन्तप्रकरणम् इति अस्ति। तत्र सुबन्तप्रकरणे मूलरूपेण सुप् प्रत्ययः तथा च अस्य सुप् प्रत्ययस्य प्रातिपदिकेन सह योजनं क्रियते चेत् रूपं कथं सिद्ध्यति इत्यस्य अध्ययनम् अस्माभिः करिष्यते। अस्मिन् सन्दर्भे सुप् प्रत्ययाः इति प्रत्ययानां सप्तप्रकारकेषु कश्चन एकः भेदः। एते सर्वे सप्तप्रकारकाः प्रत्ययाः प्रत्ययाधिकारे स्थापिताः सन्ति इति अस्माभिः पूर्वम् अधीतम्। अष्टाध्याय्याः रचनायाः मूलं समीकरणं प्रकृतिः प्लस् प्रत्ययः इस् इक्वल् टु पदम् इत्यत्र प्रथमाध्याये द्वितीये च अध्याये प्रकृत्याः स्वरूपम् इत्युक्ते प्रातिपदिकस्य स्वरूपं धातोः च स्वरूपं निर्दिष्टमस्ति। तृतीय चतुर्थ पञ्चमाध्यायेषु प्रत्ययाः सर्वे उक्ताः वर्तन्ते। तदनन्तरं च प्रकृतिप्रत्यययोः मेलनं कथं भवति इति षष्ठाध्याये सप्तमाध्याये अष्टमाध्याये च उक्तं वर्तते। अतः तत्र तृतीय चतुर्थ पञ्चमाध्यायेषु प्रत्ययाधिकारः वर्तते। तृतीयाध्यायस्य प्रथमपादस्य प्रथमं सूत्रं प्रत्ययः। अयम् अधिकारः आपञ्चमाध्यायपरिसमाप्तेः इत्युक्ते पञ्चमाध्यायस्य अन्तिमपादस्य अन्तिमं सूत्रं यावत् प्रचलति। तत्र तृतीये अध्याये स्टार्टिंग फ्रॉम 3:1:1 इत्यतः 3:4 इत्यस्य अन्तं यावत् केवलं धातुभ्यः विहिताः प्रत्ययाः उक्ताः सन्ति। मुख्यरूपेण केचन अपवादाः सन्ति, परन्तु मुख्यरूपेण तत्र धातुभ्यः विहिताः प्रत्ययाः सन्ति। चतुर्थे पञ्चमे च अध्याये तत्र प्रातिपदिकेभ्यः विहिताः प्रत्ययाः वर्तन्ते। अतः इदानीम् अस्माभिः सुबन्तप्रकरणस्य अध्ययनं क्रियमाणं वर्तते। सुप् प्रत्ययाः प्रातिपदिकेभ्यः विधीयन्ते। अतः अत्र अस्माकं ध्यानं तृतीयाध्यायस्य सूत्राणां विषये न स्यात्, अपि तु चतुर्थे पञ्चमे च अध्याये विद्यमानाः ये प्रत्ययाः तेषां विषये इदानीं चर्चां कुर्मः। तत्र चतुर्थाध्यायस्य आदौ एव ज्ञाप् प्रातिपदिकात् इति विशिष्टं सूत्रं वर्तते। अस्य सूत्रस्य इत्युक्ते अधिकारसूत्रस्य व्याप्तिः पञ्चमाध्यायस्य परिसमाप्तिपर्यन्तम् अस्ति। अत्र प्रातिपदिकात् इति शब्दः निर्दिष्टः अस्ति। अतः अस्मिन् अधिकारे विद्यमानाः प्रत्ययाः प्रातिपदिकेभ्यः विधीयन्ते। अनेनैव प्रकारेण तत्र तृतीये अध्याये प्रारम्भे धातोः इति कश्चन अधिकारः अस्ति। अतः तस्मिन् अध्याये उक्ताः प्रत्ययाः धातुभ्यः विधीयन्ते। अत्र ज्ञाप् प्रातिपदिकात् इति अधिकारः अस्ति। ज्ञाप् प्रातिपदिकात् इति सूत्रस्य विग्रहः इति शब्दस्य सन्धिच्छेदः ञि प्लस् आप् प्लस् प्रातिपदिक इति सर्वं मिलित्वा ज्ञाप् प्रातिपदिक डबल् पकारः अस्ति। ज्ञाप् प्रातिपदिक तस्य पञ्चमी एकवचनं ज्ञाप् प्रातिपदिकात्। अस्माभिः अस्माकं वर्गे अद्य अधीयमानं प्रथमं सूत्रम् इदमेव ज्ञाप् प्रातिपदिकादिति। तत्र ङि इत्युक्ते किम्, आप् इत्युक्ते किम् इति अनन्तरं वदामि। सामान्यरूपेण तत्र प्रातिपदिक इति मुख्यः विषयः। अतः अस्मिन् अधिकारे विद्यमानाः सर्वे प्रत्ययाः प्रातिपदिकेभ्यः विधीयन्ते इति अस्य सूत्रस्य सामान्यः अर्थः। किं नाम प्रातिपदिकम्? अर्थवदधातुरप्रत्ययः प्रातिपदिकं कृत्तद्धितसमासाश्च इति सूत्रद्वयम् अस्माभिः पूर्वमेव अधीतमस्ति। यः शब्दः अर्थवान् अस्ति, धातुसंज्ञकः नास्ति, प्रत्ययः प्रत्ययान्तः च नास्ति, तस्य आदिमेन सूत्रेण प्रातिपदिकसंज्ञा भवति।
किंच यः शब्दः कृत्प्रत्ययान्तः तद्धितप्रत्ययान्तः अस्ति समासप्रक्रियया वा निर्मितः अस्ति तस्य प्रातिपदिकसंज्ञा अनेन द्वितीयेन सूत्रेण सिद्ध्यति। अस्मिन्नेव सन्दर्भे अस्माभिः एकं वार्तिकं नो चेत् एका उक्तिः एकः विषयः विशेषरूपेण दृष्टः आसीत्। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्। कः अर्थः? अत्र स्त्रीप्रत्ययान्ताः ये शब्दाः यथा देवी इति स्यात्, बाला इति स्यात्, युवती इति स्यात्, एतेषां सर्वेषां शब्दानाम् अर्थोदधातुर्प्रत्ययः प्रातिपदिकमित्यनेन प्रातिपदिकसंज्ञा न सम्भवति। किमर्थमिति चेत् तेषां प्रत्ययान्तत्वम् अस्ति। किञ्च कृत्तद्धितसमासाश्च इत्यनेनापि प्रातिपदिकसंज्ञा न सम्भवति। किमर्थमिति चेत् स्त्रीप्रत्ययः कृत्प्रत्ययेभ्यः तद्धितप्रत्ययेभ्यः च भिन्नाः। अतः स्त्रीप्रत्ययान्तशब्दानां प्रातिपदिकसंज्ञा कथम् इति प्रश्ने जाते साक्षात् यद्यपि तेषां प्रातिपदिकसंज्ञा न वर्तते तथापि प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति। इत्युक्ते यत्र कमपि प्रातिपदिकम् अनुसृत्य किञ्चन कार्यम् उक्तं वर्तते, यथा अस्मिन् अधिकारे प्रातिपदिकेभ्यः भिन्नाः प्रत्ययाः उक्ताः सन्ति, एतादृशं कार्यं तस्मात् प्रातिपदिकात् स्त्री प्रत्ययं कृत्वा सिद्धे शब्दे अपि भवितुम् अर्हति। इत्युक्ते स्त्री प्रत्ययान्त शब्दाः अपि प्रातिपदिक सदृशाः एव व्यवह्रियन्ते इति अत्र अस्याः उक्तेः अस्य वार्तिकस्य आशयः। एतत् सर्वं तु अस्माभिः अधीतपूर्वम्। इदानीं पश्यामः ज्ञाप् प्रातिपदिकात् चतुर्थाध्यायस्य प्रथमपादस्य प्रथमं सूत्रं मुद्रणदोषः प्रथमं सूत्रमस्ति ज्ञाप् प्रातिपदिकात्। अस्मिन् अधिकारे किम् अस्ति इति चेत् अस्मिन् अधिकारे प्रातिपदिकेभ्यः विहिताः प्रत्ययाः पाठ्यन्ते। एते प्रत्ययाः त्रिप्रकारकाः। इदं सर्वमपि पूर्वं मया पाठितमस्ति। पुनरेकवारम् अद्य विषयः पुनः बहुभ्यः दिनेभ्यः अनन्तरम् आगतः अतः स्मारयामि। तत्र त्रिप्रकारकाः प्रत्ययाः पाठ्यन्ते। तत्र आदौ केवलं प्रथममेव सूत्रं तस्मादनन्तरमेव विद्यमानं स्वौजसमौक्षस् इति एकमेव सूत्रम्। अनेन सूत्रेण 21 सुप् प्रत्ययाः पाठ्यन्ते। एते प्रत्ययाः प्रायेण सर्वेभ्यः प्रातिपदिकेभ्यः तथा च तत्र लिङ्गविशिष्टा परिभाषा अस्माभिः दृष्टा प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्। अतः स्त्रीप्रत्ययान्तशब्देभ्यः अपि एते प्रत्ययाः विधीयन्ते। यथा राम इत्यस्मात् सुप्रत्यये कृते रामः इति पदं, नदी इत्यस्मात् सुप्रत्यये कृते नदी इति पदम् इत्यादिकम्। तदनन्तरं द्वितीयस्य प्रकारस्य प्रत्ययाः स्त्रीप्रत्ययाः। एते तु एकस्मिन् सूत्रे परिगणिताः न सन्ति। सुप्रत्ययाः तु 21, परन्तु ते सर्वे एकस्मिन्नेव सूत्रे। स्त्रीप्रत्ययाः 10 स्त्रीप्रत्ययाः सन्ति, परन्तु तेषां विधानं बहुषु सूत्रेषु मिलित्वा कृतमस्ति। 413 चतुर्थाध्यायस्य प्रथमपादस्य तृतीयं सूत्रं स्त्रियाम् इति अधिकारसूत्रमस्ति। अयम् अधिकारः 4182 समर्थानां प्रथमाद्वा इत्येतस्मात् प्राक् इत्युक्ते 4181 इति यावत् अयम् अधिकारः प्रचलति। So around 80 sutras are there, 78-80 sutras. एतेषु सर्वेषु सूत्रेषु मिलित्वा आहत्य 10 स्त्रीप्रत्ययाः पाठ्यन्ते। किमर्थम् एतानि सर्वाणि सूत्राणि केवलं दशानाम् एव प्रत्ययानां कृते आवश्यकानि इति चेत् तत्र नियमाः क्लिष्टाः सन्ति। विशिष्टप्रकारकात् शब्दात् विशिष्टे अर्थे विशिष्टे समये विशिष्टः स्त्रीप्रत्ययः करणीयः इत्येताः तत्र भिन्नाः भिन्नाः नियमाः वर्तन्ते। अतः एतानि सर्वाणि सूत्राणि तत्र आवश्यकानि। अनेन प्रकारेण अस्मिन् अधिकारे 10 स्त्रीप्रत्ययाः पाठ्यन्ते, परन्तु एतेषां प्रत्ययानां विशेषः कः इति चेत् एते प्रत्ययाः केवलं विशिष्टेभ्यः प्रातिपदिकेभ्यः एव विधीयन्ते। स्वादयः प्रत्ययः इत्युक्ते सु औजस् इत्येताः सुप्रत्ययः तु सर्वेभ्यः प्रातिपदिकेभ्यः विधीयन्ते, परन्तु स्त्रियाम् इत्यस्मिन् अधिकारे उक्ताः प्रत्ययाः केवलं विशिष्टेभ्यः प्रातिपदिकेभ्यः एव विधीयन्ते, सर्वेभ्यः प्रातिपदिकेभ्यः न विधीयन्ते। एतेषां सर्वेषां योजनेन इत्युक्ते एतेषां स्त्रीप्रत्ययानां योजनेन स्त्रीप्रत्ययान्तशब्दस्य निर्माणं भवति। यथा देव इति प्रातिपदिकाग् नीप् इति प्रत्यये कृते देवी इति स्त्रीप्रत्ययान्त प्रातिपदिकम् इति अपि उच्यते चेत् दोषः नास्ति, स्त्रीप्रत्ययान्तशब्दः इति उच्यते चेत् दोषः नास्ति, तस्य निर्माणं भवति।
अयं द्वितीयः प्रकारः। अग्रे तृतीयः प्रकारः चतुर्थाध्यायस्य प्रथमपादस्य 76 इत्यस्मात् अयं तद्धिताः इत्यस्मात् अधिकारात् तद्धितप्रत्ययानां प्रारम्भः भवति। सो ऑब्जर्व दिस, स्त्री प्रत्ययाः 4182 इति यावत् तेषां व्याप्तिः वर्तते। तस्माद् पूर्वमेव 4176 इत्यत्र तद्धिताधिकारः प्रारभते। इत्युक्ते स्त्री अधिकारः एतादृशः अस्ति फ्रॉम 413 अप टू 4182। तस्मात् पूर्वं 4176 इत्यत्र तद्धिताधिकारः प्रारभते। सः च अग्रे गत्वा पञ्चमाध्यायस्य चतुर्थपादस्य समाप्तिं यावत् तस्य व्याप्तिः वर्तते। So this is a very unique case where the adhikaras are overlapping but not fully. सामान्य रूपेण किं भवति, बहिः एकः अधिकारः अस्ति, तस्य अन्तः अन्यः अधिकारः, तस्यापि अन्तः अन्यः अधिकारः इति सामान्य रूपेण सर्वत्र चित्रं दृश्यते। यथा प्रत्ययाधिकारः, तस्य अन्तः तद्धिताधिकारः, तस्य अन्तः विशिष्टः प्राग्दिव्यतया अणधिकारः, तस्य अन्तः शेषाधिकारः। अनेन प्रकारेण नेस्टिंग अधिकाराणां सामान्य रूपेण सर्वत्र अष्टाध्याय्यां दृश्यते, परन्तु अत्र विशेषः अस्ति। अत्र एकस्य अधिकारस्य समाप्तेः प्राक् प्रारब्धः द्वितीयः अधिकारः, तम अधिकारम् उल्लङ्घ्य इत्युक्ते तस्य अधिकारस्य अन्तिमं सूत्रम् उल्लङ्घ्य अग्रे गच्छति, पञ्चमाध्यायस्य परिसमाप्तिं यावत् तस्य व्याप्तिः वर्तते। अतः अयं तद्धिताधिकारः, अस्मिन् अधिकारे 280 तद्धितप्रत्ययाः पाठ्यन्ते। लार्जेस्ट नंबर ऑफ प्रत्ययस् 280 तद्धितप्रत्ययाः पाठ्यन्ते। एते प्रत्ययाः अपि विशिष्टेभ्यः प्रातिपदिकेभ्यः, विशिष्टेभ्यः सुबन्तेभ्यः वा विभिन्नेषु अर्थेषु विधीयन्ते। यथा ढक इति प्रत्ययः अस्ति, विनतायाः अपत्यम् इत्यस्मिन् अर्थे विनतायाः इति सुबन्तात्, इत्युक्ते विनता इति प्रातिपदिकात्, तत्र सुप्रत्ययस्य अग्रे लोपे कृते प्रातिपदिकमेव अवशिष्यते, अतः प्रातिपदिकात् इति अधिकारः, परन्तु मूलरूपेण प्रारम्भे तत्र सुबन्तात् प्रत्ययविधानं भवति। एतत् सर्वम् अस्माभिः अग्रे तद्धितप्रकरणस्य अध्ययनसमये विस्तरेण द्रष्टव्यम्। विनतायाः अपत्यम् इत्यत्र विनतायाः इति सुबन्तात् ढक् प्रत्यये कृते वैनतेय इति अन्तिमं प्रातिपदिकं सिद्ध्यति। अयम् अधिकारः आपञ्चमाध्याय परिसमाप्तेः, पञ्चमाध्यायस्य परिसमाप्तिं यावत् अस्य व्याप्तिः प्रचलति। एतत् सर्वं तु प्रत्याधिकारस्य संक्षेपरूपेण विवरणं मया कृतम्। इदानीम् अत्र सुबन्तप्रकरणम् अस्माभिः अधीयमानमस्ति, अतः अस्मिन् प्रकरणे सुप् प्रत्ययानां विषये तथा च एते सुप् प्रत्ययाः प्रातिपदिकेभ्यः कथं विधीयन्ते, तत्र प्रक्रिया कीदृशी भवति, एतेषां विषये तु अग्रे अस्मिन् एव प्रकरणे सर्वेषु वर्गेषु विस्तरेण अस्माभिः अध्ययनं करणीयमेव अस्ति। परन्तु तस्मात् पूर्वं किञ्चित् 5 निमेषाः यावत् स्त्री प्रत्ययानां विषये, इत्युक्ते स्त्रियाम् इति अधिकारे विद्यमानाः ये 10 प्रत्ययाः तेषां विषये किञ्चित् पाठयामि। किमर्थमिति चेत् सुबन्तप्रक्रियायां स्त्री प्रत्ययं दृष्ट्वा अग्रे विशिष्टं कार्यम् उच्यते। इत्युक्ते सुप्रत्ययः यदि स्त्री प्रत्ययान्त शब्दात् विहितः अस्ति तर्हि अन्यत् कार्यं भवति, यदि तत्र स्त्री प्रत्ययः न विद्यते तर्हि अन्यत् कार्यं भवति। अनेन प्रकारेण स्त्री प्रत्ययस्य उपस्थितौ विशिष्टं प्रत्यये नो चेत् अंगे परिवर्तनं भिन्नेषु सूत्रेषु तत्र सुबन्तप्रक्रियायाम् उक्तम् अस्ति। अतः सुबन्तप्रक्रियायाः सम्यक् अध्ययनार्थम् आदौ तत्र स्त्री प्रत्ययानां संक्षेपरूपेण परिचयः अपि अस्माभिः भवेत्। विस्तरेण तु न पश्यामः, विस्तरेण तु अग्रिमं प्रकरणं 6th मॉड्यूल ऑफ आवर कोर्स, तत्र स्त्री प्रत्ययानां सर्वेषां विशिष्टानां सूत्राणां तत्र अध्ययनम् अस्माभिः करिष्यते। परन्तु इदानीं केवलं संक्षेपेण दशानां स्त्री प्रत्ययानां विषये किञ्चित् अध्ययनं कुर्मः। अतः तत्र अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमपादस्य तृतीयं सूत्रं स्त्रियाम् इत्यत्र 10 स्त्रीप्रत्ययाः पाठिताः सन्ति। के के एते 10 स्त्रीप्रत्ययाः? तत्र प्रामुख्येन 3 प्रत्ययाः टाप, डाप, शाप बहु एकसदृशम् एव श्रूयन्ते, परन्तु तादृशं नास्ति। एतेषां ट इति किमर्थं स्थापितं, ड इति किमर्थं स्थापितं, च इति किमर्थं स्थापितम् इति सर्वं तस्य कारणं वर्तते, अनन्तरं यथोचितं समये पश्यामः। परन्तु तत्र टाप, डाप,
चाप सर्वत्र पकारः इत्सम्यकः किंच प्रारंभे विद्यमानः टकारः डकारः चकारः अपि इत्सम्यकः सर्वेषां लोपं कृत्वा आ इति दृश्यरूपं तत्र अवशिष्यते। अतः सर्वेषाम् अपि प्रत्ययानां दृश्यरूपम् आ इत्येव। किमर्थं त्रयः भिन्नाः प्रत्ययाः तद् इदानीं तस्य चिन्तनं नावश्यकम्, अनन्तरम् अग्रिमे प्रकरणे तस्य अध्ययनं कुर्मः। परन्तु केवलम् आ इति एतेषां दृश्यरूपम्, एते सर्वे प्रत्ययाः आप इति तेषाम् अन्ते विद्यते। अतः एते त्रयः प्रत्ययाः आप प्रत्ययाः इति नाम्ना अपि परिगणिताः सन्ति। एतदुदाहरणं बाल इति प्रातिपदिकात् टाप् प्रत्यये कृते बाला इति स्त्री प्रत्ययान्तशब्दः, सीमन् इति प्रातिपदिकात् डाप प्रत्यये कृते सीमा इति शब्दः, कौसल्य इति प्रातिपदिकात् चाप प्रत्यये कृते कौसल्या इति शब्दः। अनेन प्रकारेण एते आप प्रत्ययान्ताः शब्दाः इत्युक्ते एते आबन्ताः शब्दाः अस्माभिः सामान्यरूपेण आकारान्त स्त्रीलिंग शब्दाः नाम्ना ज्ञाताः सन्ति। अस्माकं प्रारम्भिकेषु व्याकरणवर्गेषु आकारान्त स्त्रीलिङ्गशब्दाः इति नाम्ना अस्माभिः यत्किमपि पठ्यते तत्सर्वं प्रायेण आप प्रत्ययान्तशब्दाः सन्ति। ते सर्वे आबन्ताः सन्ति। इत्युक्ते टाप प्रत्ययस्य चाप प्रत्ययस्य नो चेत् डाप प्रत्ययस्य योजनेन निर्मिताः शब्दाः सन्ति। परन्तु एतत् 100% 1-to-1 मैपिंग अस्ति इति न। इत्युक्ते आप प्रत्यान्त शब्दाः सर्वेपि आबन्ताः, ते सर्वेपि आकारान्त स्त्रीलिंग शब्दाः अवश्यं सन्ति। परन्तु केचन अन्ये आकारान्त स्त्रीलिंग शब्दाः कृदन्ताः अपि सन्ति। केचन कृत् प्रत्ययाः एतादृशाः सन्ति येषां योजनेन अपि आकारान्त स्त्रीलिंग शब्दाः एव सिद्ध्यन्ति। अतः मूलं प्रातिपदिकमस्ति, तस्मात् टाप डाप चाप इति प्रत्ययः क्रियते चेत् अवश्यमेव आकारान्त स्त्रीलिंग शब्दः सिद्ध्यति, तत्र संशयः नास्ति। परन्तु तस्मात् प्रातिपदिकात् कश्चन विशिष्टः कृत् प्रत्ययः क्रियते, यथा विच् इति कश्चन कृत् प्रत्ययः अस्ति। अयं कृत् प्रत्ययः क्रियते चेत् कश्चित् धातुः अस्ति, धातोः विशिष्टः कृत् प्रत्ययः क्रियते चेत् तत्र आकारान्त स्त्रीलिंग शब्दः अपि सिद्ध्यति। भवद्भिः एतादृशाः शब्दाः अधीतपूर्वाः प्रायेण न सन्ति। एकम् उदाहरणं गोपा। गो इति उपपदं, गो इत्युक्ते धेनुः कौ, पा इत्युक्ते रक्षणं, रक्षणं करोति इति आशयः। सा स्त्री या धेनुः पालयति इत्युक्ते तेषां पोषणं करोति, रक्षणं करोति, सा स्त्री गोपा इति नाम्ना ज्ञायते। गो इति शब्दः, पा इति धातुः, विच इति कृत् प्रत्ययः, अनेन गो प्लस पा प्लस विच इत्यनेन गोपा इति शब्दः सिद्ध्यति। अयं शब्दः पुल्लिङ्गे अपि अस्ति, सः गोपाः इति अपि वक्तुं शक्यते। अतः अयम् आकारान्त पुल्लिङ्ग शब्दः अपि अस्ति, अयम् आकारान्त स्त्रीलिङ्ग शब्दः अपि अस्ति, सा गोपाः इति अपि वक्तुं शक्यते। परन्तु अयं शब्दः आबन्तः नास्ति। इत्युक्ते अत्र अन्ते टाप् डाप् चाप् इत्येतेभ्यः कश्चन प्रत्ययः न वर्तते। एतत् सर्वं टाप् डाप् चाप् इति प्रत्ययानां विषये। एते त्रयः प्रत्ययाः स्त्र्यधिकारे सन्ति। अनेनैव प्रकारेण अन्ये त्रयः प्रत्ययाः नीप, नीष, नीन इति एते त्रयः प्रत्ययाः अग्रे स्त्र्यधिकारे उक्ताः सन्ति। टाप् डाप् चाप् इत्येतत् सदृशम् एव अत्रापि प्रत्ययाः समानरूपेण एव श्रूयन्ते, परन्तु तत्र अन्ते विद्यमानः पकारः षकारः नकारः पृथक् पृथक् किमर्थं स्थापितः तस्य कारणमस्ति, इदानीं चर्चा मास्तु। अनेनैव प्रकारेण आदौ नकारः इत्संज्ञकः, अन्ते प श न इत्येते सर्वे इत्संज्ञकाः, सर्वेषां लोपं कृत्वा इ इति दृश्यरूपं वर्तते। अनेन प्रकारेण स्त्रियाम् अधिकारे विद्यमानानां त्रयाणां प्रत्ययानाम् आ इति दृश्यरूपम्, अपराणां त्रयाणां प्रत्ययानाम् इ इति दृश्यरूपम्।
एते सर्वे प्रत्ययाः येषाम् इ इति दृश्यरूपमस्ति, एते सर्वे ङी प्रत्ययाः, तत्र ङी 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 इति पुनः पुनः श्रूयते, अतः ङी प्रत्ययाः नाम्ना अपि ज्ञायन्ते। अनेन प्रकारेण टाब् डाप् चाप् एते आप प्रत्ययाः, ङीप् ङीष् ङीन् एते ङी प्रत्ययाः। किम् उदाहरणं? देव इति प्रातिपदिकात् ङीप प्रत्यये कृते देवी इति भवति। गौर इति प्रातिपदिकात् ङीष् प्रत्यये कृते गौरी इति भवति। ब्राह्मण इति प्रातिपदिकात् ङीन् प्रत्यये कृते ब्राह्मणी इति भवति। एते सर्वे ङीप् प्रत्ययान्त, एते सर्वे ङी प्रत्ययान्त शब्दाः, ङीप् ङीष् ङीन् प्रत्ययान्तः इत्युक्ते ङी प्रत्ययान्त शब्दाः एते ण्यन्ताः इति नाम्ना अपि ज्ञायन्ते। आप प्रत्ययान्त शब्दाः आबन्ताः, आप प्लस अंत, झलाम जशोन्ते इति जष्ट्वे आबन्त, नी प्लस अंत इको यणचीति यणादेशे ण्यन्त, नी प्रत्ययान्त शब्दाः ण्यन्ताः। यथा आबन्ताः सर्वे आकारान्त स्त्रीलिङ्गाः, तथैव ण्यन्ताः सर्वे ईकारान्त स्त्रीलिङ्गाः। यथा गौरी इति अस्ति, देवी इति अस्ति, घटी इति अस्ति, ब्राह्मणी इति अस्ति, बहवः सुपरिचिताः शब्दाः दीर्घ ईकारान्त स्त्रीलिङ्ग शब्दाः ङीप् ङीष् ङीन् प्रत्ययान्ताः। अत्रापि रिवर्स नास्ति, इत्युक्ते केचन दीर्घ इकारान्त स्त्रीलिंग शब्दाः ङीप् ङीष् ङीन् प्रत्ययान्ताः न सन्ति, अपितु कृत् प्रत्ययान्ताः सन्ति, उणादि प्रत्ययान्ताः वा सन्ति। तत्र उणादि प्रकरणे अपि केचन प्रत्ययाः विद्यन्ते। एते प्रत्ययाः यदा धातुभ्यः विधीयन्ते तदा दीर्घ ईकारान्त स्त्रीलिंग शब्दस्य निर्माणं भवति। अतः सर्वे दीर्घ ईकारान्त स्त्रीलिंग शब्दाः स्त्री प्रत्ययान्ताः एव स्युः इति न आवश्यकम्। किञ्चित् शनैः वदामि, अत्र भेदं पश्यतु। स्त्री प्रत्ययान्त इति एकः शब्दः, स्त्रीलिंग इति अपरः शब्दः। गोपा इति स्त्रीलिंग शब्दः अस्ति। लिंग इत्युक्ते भाषायां यथा प्रयोगः भवति, सा इति सर्वनाम्नः सह यस्य प्रयोगः भवति सः स्त्रीलिंग शब्दः, परन्तु अयं स्त्री प्रत्ययान्त शब्दः नास्ति। बहवः एतादृशाः शब्दाः सन्ति ये स्त्रीलिंग शब्दाः सन्ति, मति इति उदाहरणं, परन्तु स्त्री प्रत्ययान्त शब्दः न वर्तते। अनेनैव प्रकारेण अत्र दीर्घ इकारान्ते अपि देवी गौरी ब्राह्मणी एते स्त्री प्रत्ययान्ताः स्त्रीलिंगवाचकाः शब्दाः, परन्तु लक्ष्मी इति शब्दः अस्ति, धी इति शब्दः अस्ति, श्री इति शब्दः अस्ति, एते सर्वेपि शब्दाः स्त्रीलिंगवाचक शब्दाः अवश्यं सन्ति, परन्तु एते स्त्री प्रत्ययान्त शब्दाः न। यथा लक्ष्मी इति शब्दः ङी प्रत्ययान्तः नास्ति, ङीष् प्रत्ययान्तः नास्ति, ङीन् प्रत्ययान्तः नास्ति। यथा देव इति प्रातिपदिकात् ङी प्रत्यये कृते देवी इति सिद्ध्यति, तादृशं लक्ष्म इति किमपि प्रातिपदिकं नास्ति। लक्ष्म इति शब्दः एव नास्ति, अतः तस्मात् ङीप् ङीष् ङीन् प्रत्ययस्य योजनमपि न सम्भवति। तर्हि लक्ष्मी इति शब्दः कथं सिद्ध्यति इति चेत्, लक्ष इति धातोः ई इति प्रत्ययः, तस्य प्रत्ययस्य मुट् इति आगमः, टित्वात् आद्यवयवः, अनेन प्रकारेण लक्ष प्लस मुट् प्लस ई इति मेलनं कृत्वा लक्ष्मी इति शब्दः सिद्ध्यति। अयं तु बहु प्रसिद्धः शब्दः। धी श्री इत्येते अपि बहवः प्रसिद्धाः शब्दाः, एते सर्वेपि दीर्घ ईकारान्त शब्दाः, स्त्रीलिंग शब्दाः, परन्तु स्त्री प्रत्ययान्ताः न सन्ति। अतएव लक्ष्मी शब्दस्य प्रथमा एकवचनं लक्ष्मीः इति भवति, नदी शब्दस्य प्रथमा एकवचनं नदी इति भवति, देवी शब्दस्य प्रथमा एकवचनं देवी इति भवति, ब्राह्मणी शब्दस्य प्रथमा एकवचनं ब्राह्मणी इति भवति। यत्र यत्र ङीप् ङीष् ङीन् प्रत्ययः अस्ति तत्र तत्र सुलोपः जायते, अस्माभिः अग्रे अध्येतव्यं। यत्र यत्र ङीं ङीष् ङीष् ङीन् प्रत्ययः नास्ति तत्र तत्र सुलोपः न जायते। अतएव धी शब्दस्य प्रथम एकवचनं धीः इति भवति, श्री शब्दस्य प्रथम एकवचनं श्रीः इति भवति। अनेन प्रकारेण कानिचन रूपाणि भिद्यन्ते। आकारान्त शब्देषु
ये शब्दाः आबन्ताः न सन्ति परन्तु आकारान्त स्त्रीलिङ्गशब्दाः सन्ति ते प्रायेण भवद्भिः न अधीतपूर्वाः, परन्तु दीर्घ इकारान्तेषु प्रसिद्धाः शब्दाः लक्ष्मी धी श्री इत्यादिकाः भवद्भिः अवश्यम् अधीताः स्युः। एते षट् प्रत्ययाः टाप् डाप् चाप् ङीप् ङीष् ङीन् एते मुख्याः प्रत्ययाः स्त्रियाम् इति अधिकारे विद्यमानाः। अन्ये चत्वारः प्रत्ययाः अपि सन्ति। ऊङ् इति कश्चन प्रत्ययः अस्ति, ति इति कश्चन प्रत्ययः अस्ति, फ इति कश्चन प्रत्ययः अस्ति, ह्यङ् इति कश्चन प्रत्ययः अस्ति। अनेन प्रकारेण एते चत्वारः अवशिष्टाः। एतेषां विषये किमपि विशेषं नास्ति। यथा टाप् डाप् चाप् इत्येतेषां विषये मया किञ्चित् विस्तरेण उक्तं, तथैव ङीप् ङीष् ङीन् इत्येतेषां विषये अपि विस्तरेण उक्तं। तथैव अत्र ऊङ् तीष् फ श्यङ् इत्येतेषां विषये किमपि न वक्तव्यम्। एते प्रत्ययाः विशिष्टेभ्यः प्रातिपदिकेभ्यः विधीयन्ते। एतेषाम् अत्र उदाहरणानि प्रदर्शितानि सन्ति। सुबन्तप्रक्रियायाम् ऊङ् ति ष्फ श्यङ् इत्येतेषां विशिष्टं प्रयोजनं न वर्तते। अन्येषां तु अस्ति, टाप् डाप् चाप् ङीप् ङीष् ङीन् इत्येतेषाम् अस्ति, अतः तेषां विषये इदानीं मया विस्तरेण उक्तं, परन्तु अवशिष्टाः प्रत्ययाः एते चत्वारः, तेषां चर्चा अत्र न आवश्यकी। अनेन प्रकारेण मया स्त्रीप्रत्ययानाम् एकः संक्षेपः इदानीम् उक्तः अस्ति। इदानीम् अस्माकम् अध्ययनं ध्यानं पुनः एकवारं सुप्रत्ययान् प्रति भवेत्। तत्र एकविंशतिः सुप्रत्ययाः सु औजस् औट् शस् टाभ्यां भिस् ङेभ्यां भ्यस् ङसि इत्संज्ञकः इकारः अनुनासिकः ङसिभ्यां भ्यस् ङस् ओस् आम् ङि ओस् सुप्। अत्र ङि इत्यत्र इकारः इत्संज्ञकः नास्ति, अतः तत्र अनुनासिकचिह्नं न प्रदर्शितं, परन्तु ङसि इत्यत्र इकारः इत्संज्ञकः अस्ति, तत्र अनुनासिकचिह्नं प्रदर्शितम्। अनेनैव प्रकारेण सु प्रथमैकवचने उकारः इत्संज्ञकः अस्ति, परन्तु सुप अन्तिमे प्रत्यये उकारः इत्संज्ञकः नास्ति, अतः अनुनासिकचिह्नं न प्रदर्शितम्। अनेन प्रकारेण चतुर्थाध्यायस्य प्रथमपादस्य द्वितीयं सूत्रं, लेट् मी जस्ट रीड इट वन्स। स्वौज समौच्छ स्वौज समौच्छष्टाभ्यां भिस्ङेभ्यां भ्यस् ङसि भ्यां भ्यस् ङसो सांज्ञो सुप्। I never pronounce this sutra like this. I usually pronounce it as suvauja samaucha stabhyam. It's easier to remember. अनेन सूत्रेण एकविंशतिः प्रत्ययाः उक्ताः। एते सर्वेपि सुप अयमपि प्रत्याहारः आदिस्थः सु इति अन्तिमः आदिस्थः सु इति अन्तिमः प इति आदिरन्त्येन सहेता इति सूत्रेण अत्र सुप इति प्रत्याहारस्य निर्माणं कृतम् अस्ति। एते सर्वेपि एकविंशतिः सुप् प्रत्ययाः विभक्तिश्च इति सूत्रेण विभक्तिसंज्ञकाः भवन्ति। विभक्तिश्च इति सूत्रम् अस्माभिः पूर्वमेव अधीतं। क्लास नंबर 24, सूत्र नंबर 33. It is shown on the screen over here. अत्र क्लास नंबर 24 सूत्र नंबर 33 विभक्तिश्च इति सूत्रम् अस्माभिः अधीतमस्ति। सुप् तिङौ विभक्तिसंज्ञौ स्तः इत्युक्ते सुप् प्रत्ययाः तिङ् प्रत्ययाः च विभक्तिसंज्ञकाः सन्ति। तिङ् प्रत्ययानां विषये इदानीं चिन्तनं मास्तु, सुप् प्रत्ययाः विभक्तिसंज्ञकाः सन्ति। अनेन प्रकारेण एकविंशतिः सर्वे सुप् प्रत्ययाः विभक्तिसंज्ञकाः सन्ति। एतेषां त्रयाणां गणनम् एकः गणः कृतः। तत्र तस्मिन् वर्गे अपि मया अस्मिन् विषये उक्तं। काशिकाकारेण अस्मिन् सूत्रे त्रीणि त्रीणि इत्यस्य अनुवृत्तिः कृता अस्ति। इत्युक्ते विभक्तिः सर्वेपि एकविंशति प्रत्यया विभक्तिसंज्ञकः, परन्तु त्रीणि त्रीणि तत्र पुनः परिगणनम् एकस्मिन् गणे क्रियते। अतः सु औजस् इति त्रीणि प्रथमा संज्ञकाः, तदनन्तरम् अम् औक्षस् इति त्रीणि द्वितीया संज्ञकाः। अनेन प्रकारेण त्रीणि त्रीणि इत्यस्य अनुवृत्तिं कृत्वा एते सर्वेपि त्रयाणां प्रत्ययानां समूहाः प्रथमा विभक्तिः द्वितीया विभक्तिः इत्यादिभिः नामभिः परिगण्यन्ते। एतानि सर्वाणि प्रथमा द्वितीया इत्यस्मात् आरभ्य सप्तमी इति नामानि प्राचीनैः वैयाकरणैः दत्तानि सन्ति। पाणिनिना स्वस्य सूत्रपाठे एतेषां संज्ञारूपेण विधानं कृतं न लभ्यते, परन्तु एतानि सर्वाणि पाणिनिना स्वस्य सूत्रपाठे अवश्यं प्रयुक्तानि वर्तन्ते।
अनेन प्रकारेण अत्र त्रयाणां समूहः जातः। इदानीं प्रत्येकं समूहे विद्यमानाः प्रत्ययाः सुपः इति सूत्रेण, इदं सूत्रं तु अधीतपूर्वं नास्ति, अस्माभिः अद्य अग्रे द्रक्ष्यते, अतः सुपः इति सूत्रेण क्रमेण एकवचन द्विवचन बहुवचन संज्ञकाः भवन्ति। अतः आदौ सर्वेपि प्रत्ययाः विभक्तिसंज्ञकाः। तत्र त्रयाणां समूहं कृत्वा प्रथमा विभक्तिः, द्वितीया विभक्तिः अनेन प्रकारेण नाम दीयते। तत्र विशेषः ज्ञेयः, प्रथमा विभक्तिः इत्युक्ते सु औजस् इति समूहस्य विभक्तिः इति संज्ञा अस्ति इति न, प्रत्येकं प्रत्ययस्य विभक्तिः इति संज्ञा अस्ति। पुनरेकवारं तत्र 33rd सूत्रं दर्शयामि। कः अर्थः? सुप् प्रत्ययाः विभक्ति संज्ञकाः सन्ति इत्युक्ते प्रत्येकं प्रत्ययः पृथग् रूपेण विभक्ति संज्ञकः अस्ति। तत्र आदिस्थाः त्रयः ये विभक्तिसंज्ञकाः प्रत्ययाः, तेषां समूहस्य प्रथमा विभक्ति इति नाम अस्माकं व्यवहारे प्रसिद्धम् अस्ति। परन्तु प्रथमा विभक्ति इति समूहस्य विभक्ति नाम न, समूहस्य केवलं प्रथमा इति नाम। तत्र प्रथमा अस्मिन् समूहे सु इति विभक्तिसंज्ञकः प्रत्ययः, औ इति अपरः विभक्तिसंज्ञकः प्रत्ययः, जस् इति तृतीयः विभक्तिसंज्ञकः प्रत्ययः अनेनैव प्रकारेण अग्रे अपि ज्ञेयम्। एतादृशं त्रयाणां समूहाः, तस्य विभक्ति प्रथमा द्वितीया इति नामभिः परिगणनं। तत्र प्रत्येकस्मिन् समूहे विद्यमानाः प्रत्ययाः क्रमेण एकवचन द्विवचन बहुवचन संज्ञकाः भवन्ति। So this is basically assigning unique index in a matrix. Row number 5, column number 3. So 5,3. अनेन प्रकारेण ग्रिड अस्ति, तस्य प्रत्येकं वस्तुनः विशिष्टरूपेण क्रमाङ्कः दीयते। तादृशम् एव अत्र द रोज आर कॉल्ड विभक्तिस्, द कॉलम्स आर कॉल्ड वचन, इंडिविजुअल आइडेंटिटी इज एस्टैब्लिश्ड। अन्यः कश्चन विषयः, अत्र सप्त एव विभक्तयः इत्युक्ते सप्त एव समूहाः सन्ति। अस्माभिः संबोधनम् इति अपि स्वीक्रियते। तत्र संबोधनम् इति पृथग् विभक्तिः न, प्रथमा विभक्तेः एव सु औजस् इति प्रत्ययाः संबोधनार्थम् अपि प्रयुज्यते। अतः राम प्लस सु इत्यत्र संबोधन प्रक्रियायां राम इति विसर्गरहितं रूपं सिद्ध्यति। प्रथमायाः प्रक्रियायां रामः इति विसर्गसहितं रूपं सिद्ध्यति। अनेन प्रकारेण संबोधनस्य प्रक्रिया भिन्ना अस्ति, परन्तु तत्र प्रत्ययाः तु सु औजस् इत्येते एव। यथा एतद् उदाहरणम् अहं नित्यं वदामि, यथा तिङन्तेषु लट् लकारस्य प्रत्ययः अपि मूलरूपेण तीतः तिप्तस्झि सिप्तस्थ इत्येते एव। लङ् लकारस्य प्रत्ययः अपि मूलरूपेण ते एव। लोट् लकारस्य प्रत्ययः अपि मूलरूपेण ते एव। अष्टादश एव तिङ् प्रत्ययाः सन्ति, तिप्तस्झि सिप्तस्थ इत्यादिकं। सर्वेषां लकाराणां ते एव प्रत्ययः, परन्तु प्रक्रियायाम् अग्रे भेदः जायते। अनेनैव प्रकारेण प्रथमायाः ये प्रत्ययाः ते एव संबोधनस्य प्रत्ययाः। संबोधनम् इति पृथग् विभक्तिः नास्ति, अतः बहुत्र बहुषु पुस्तकेषु संबोधन प्रथमा इति अपि निर्देशः कृतः वर्तते। कुत्रचित् तु यत्र शब्दानाम् इदं टेबल दीयते, तत्र प्रथमा इत्यस्मात् अनन्तरं संबोधनं तस्य रूपाणि दत्वा अग्रे द्वितीया तृतीया चतुर्थी इति रूपाणि पाठ्यन्ते। सामान्यरूपेण तु यथा मया अध्ययनं कृतं पाठशालायां, तदा तु प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी संबोधनम् इति प्रकारेण अस्माभिः मया अध्ययनं कृतं। परन्तु कुत्रचित् पुस्तकेषु प्रथमा संबोधनं द्वितीया तृतीया चतुर्थी अनेन प्रकारेण अपि रूपाणि दत्तानि सन्ति। तत्र क्रमस्य कोऽपि विशेषः नास्ति। अत्र किं अतः अत्र किम् अवगन्तव्यं, संबोधनम् इति पृथग् विभक्तिः न, प्रथमा विभक्तेः एव प्रत्ययाः संबोधनार्थं प्रयुज्यन्ते। लेट् मी टेक अ पॉज, आई एम प्रोबेबली रनिंग फास्ट, परन्तु अत्र प्रश्नाः सन्ति चेत् अवश्यं पृच्छन्तु। अग्रे गच्छामः। मोस्ट ऑफ दीज थिंग्स आर आई थिंक वेरी ट्रिवियल एंड बेसिक। रत्नाकर महोदय। रत्नाकर महोदय।
Am I audible now? हाँ, Namaste, Acharya. नमस्ते। You said something at the. You gave the word the and said something which I missed because I've been writing whatever. It's like a running roads for me. I don't know हाँ, what I हाँ, missed it. अस्तु, चिंता मास्तु, you can always listen to the recording, and I mean, because you brought up this point, my sincere suggestion is don't take down any notes while I'm teaching. Pay full attention, because the classes are anyway overloaded. So I request you all to listen it twice, thrice, four times, at least twice, and at that time you should write down notes. बट आई एक्सप्लेन वंस अगेन। धी इति यः शब्दः अस्ति सः स्त्री प्रत्ययान्तः नास्ति, इत्युक्ते अस्य शब्दस्य अन्ते ङी ङी ष्णी इत्येतेषु कश्चन प्रत्ययः न विद्यते इति एव तस्मिन् समये मया उक्तं। यथा लक्ष्मी इति अन्यः शब्दः अस्ति, तथैव धी इति शब्दः, अयं विच् प्रत्ययान्त शब्दः अस्ति लक्ष्मी इति, धी इति क्विप् प्रत्ययान्त शब्दः अस्ति। अनेनैव प्रकारेण भिन्नाः प्रत्ययाः सन्ति। श्वस्तने वर्गे अस्मिन् विषये मया विस्तारेण इतोपि वक्ष्यते। अग्रे गच्छामः। सुप्रत्ययानां प्रयोगस्य विषये किञ्चित् इदानीं वदामि। इदानीं किमस्ति, प्रत्येकं सुप्रत्ययस्य सेपरेट् ऐडेण्टिटी। चतुर्थी द्विवचनं, पंचमी बहुवचनम्, अनेन प्रकारेण विशिष्टं तस्य नाम इदानीम् अस्माभिः अवगतम्। एते सर्वेपि सुप्रत्ययाः ज्ञाप् इत्यस्मिन् अधिकारे उक्ताः सन्ति। एते प्रत्ययाः प्रातिपदिकेभ्यः विधीयन्ते। I have purposely omitted the ज्ञाप् part. I am going to come to that in a moment. परंतु प्रातिपदिकेभ्यः विधीयन्ते। किंच एतेभ्यः प्रातिपदिकेभ्यः स्त्री प्रत्यय संयोजनेन ये शब्दाः सिद्ध्यन्ति, तेभ्यः अपि लिङ्गविशिष्टपरिभाषायाः प्रयोगं कृत्वा, प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं, तस्याः परिभाषायाः प्रयोगं कृत्वा एते प्रत्ययाः अवश्यं हि विधीयन्ते। एते प्रत्ययाः इत्युक्ते के प्रत्ययाः? एकविंशतिः सुप् प्रत्ययाः। इदानीं तत्र प्रश्नः, राम इति प्रातिपदिकमस्ति। राम इति प्रातिपदिकात् राम इति प्रातिपदिकात् कश्चन सुप्रत्ययः प्रयोक्तव्यः। परन्तु मत्सकाशे तु एकविंशतिः प्रत्ययाः सन्ति, लॉट्स ऑफ चॉइसेस। कः प्रत्ययः तत्र मया चेतव्यः? कस्य योजनं तत्र करणीयम्? एकवचनसंज्ञकस्य करणीयं, द्विवचनसंज्ञकस्य करणीयं वा बहुवचनसंज्ञकस्य करणीयं? प्रथमायाः करणीयं, द्वितीयायाः करणीयम् उत सप्तम्याः करणीयं? कस्य प्रत्ययस्य चयनं करोमि इति तत प्रश्ने जाते उपप्रश्नः, विशिष्टवचनसंज्ञकः प्रत्ययः कदा प्रयोक्तव्यः? एकवचनस्य प्रत्ययः कदा? द्विवचनस्य प्रत्ययः कदा? बहुवचनस्य प्रत्ययः कदा इति प्रश्ने जाते तस्य उत्तरं द्व्येकयोर्द्विवचनैकवचने तथा च बहुषु बहुवचनम् इत्येताभ्यां सूत्राभ्यां दीयते। एते सूत्रे अपि अस्माभिः अद्य पठनीये स्तः। द्व्येकयोर्द्विवचनैकवचने द्वित्वस्य निर्देशार्थं, यदि तस्य प्रातिपदिकस्य संख्याद्वयं वर्तते, द्वित्वस्य निर्देशार्थं द्विवचनसंज्ञकप्रत्ययः, एकत्वस्य निर्देशार्थम् एकवचनसंज्ञकप्रत्ययः। द्व्येकयोः द्विवचन एकवचने सरलमेव सूत्रं। द्वित्वम् इत्युक्ते रामपदार्थस्य संख्याद्वयमस्ति चेत् रामशब्दात्, रामप्रातिपदिकात् द्विवचनस्य प्रत्ययः प्रयोक्तव्यः। रामपदार्थस्य एका एव संख्या अस्ति चेत् एकवचनसंज्ञकः प्रत्ययः। रामपदार्थस्य द्व्यधिका संख्या वर्तते चेत् बहुषु बहुवचनं, बहुत्वस्य निर्देशार्थं बहुवचनसंज्ञकप्रत्ययः प्रयोक्तव्यः। परन्तु तत्रापि संपूर्णम् उत्तरं न लब्धम्। इदं चिन्तयामः, बहवः रामाः सन्ति, अतः बहुवचनसंज्ञकस्य प्रत्ययाः प्रयोक्तव्याः। परन्तु तत्रापि सप्त भिन्नाः प्रत्ययाः सन्ति। प्रथमायामपि बहुवचनमस्ति, द्वितीयायामपि बहुवचनमस्ति, सप्तम्यामपि बहुवचनमस्ति। अतः विशिष्टविभक्तिसंज्ञकाः प्रत्ययाः कदा प्रयोक्तव्याः इति प्रश्नस्य उत्तरम् अग्रिमे प्रकरणे पश्यामः। कारकप्रकरणं, विभक्तिप्रकरणम् इति 6th प्रकरणमस्ति अस्माकं वर्गस्य। अस्मिन् प्रकरणे, अग्रिमे प्रकरणे अस्य प्रश्नस्य उत्तरं पश्यामः। इत्युक्ते प्रथमायाः प्रत्ययः कदा, सप्तम्याः प्रत्ययः कदा, पञ्चम्याः प्रत्ययः कदा इति सर्वं तत्र पश्यामः। अतः विशिष्टवचनसंज्ञकाः प्रत्ययाः कदा प्रयोक्तव्याः, तस्य उत्तरं मया इदानीमेव दत्तं। पदार्थानां संख्यां दृष्ट्वा विशिष्टवचनस्य प्रत्ययः प्रयोक्तव्यः। विशिष्टविभक्तिसंज्ञकः प्रत्ययः कदा प्रयोक्तव्यः, तस्य उत्तरम् इदानीं सुबन्तप्रकरणे न पश्यामः, अग्रिमे प्रकरणे अस्माभिः तत् अध्येतव्यम्। तर्हि अत्र इदानीम् अस्मिन् प्रकरणे किं कर्तव्यं? सुबन्तप्रकरणे अस्माभिः किं पाठ्यते इति चेत्,
विशिष्टस्य वचनस्य विशिष्टायाः विभक्तेः चयनाद् अनन्तरम् इत्युक्ते द्विवचनस्य प्रत्ययः प्रयोक्तव्यः तथा च सप्तम्याः प्रत्ययः प्रयोक्तव्यः इति कथञ्चित् यदा निर्णयः भवति तदा सप्तम्याः द्विवचनस्य ओस् इति प्रत्ययः इदानीम् अयं प्रत्ययः प्रयोक्तव्यः इति निर्णये जाते अयं प्रत्ययः कथं प्रयोक्तव्यः रामशब्दात् ओस् इति प्रत्यये कृते किं प्रक्रिये अन्तिमं रूपं का च तत्र प्रक्रिया इत्यस्य अध्ययनम् अत्र सुबन्तप्रकरणे करणीयम् अतः विशिष्टस्य वचनस्य विशिष्टायाः विभक्तेः वा चयनादनन्तरं तस्य प्रत्ययस्य योजनेन अन्तिमं पदं कथं सिद्ध्यति इत्यस्य प्रक्रिया अत्र अस्मिन् सुबन्ते प्रकरणे दशसु वर्गेषु मिलित्वा पठामः तत्र इदानीम् अद्यतनस्य पाठस्य प्रथमं सूत्रं ज्ञाप् प्रातिपदिकात् लेट् मी एक्चुअली गो टू द कोर्स पेज सूत्रा लिस्ट दृश्यते so on the sutra list I have populated all the sutras starting from sup pratyaya so jnap pratipadik is our first sutram for today sequentially it is 126th sutram in our course we are going to run all the way till 50 classes till 215 sutras so 90 sutras we are going to cover in this particular 10 classes in this module तत्र सुप्रत्ययः इति अद्यतनः पाठः तत्र ज्ञाप् प्रातिपदिकात् इति प्रथमं सूत्रं ञन्तात् आबन्तात् प्रातिपदिकात् चेति पञ्चमाध्याये परिसमाप्ते अधिकारः सो दिस् इस् एन् अधिकारसूत्रम् अस्य अधिकारस्य व्याप्तिः पञ्चमाध्यायस्य परिसमाप्तिं यावत् वर्तते नी प्लस् आप् प्लस् प्रातिपदिकात् इति पदविग्रहः प्रत्ययः इति अधिकारः परश्च सर्वे प्रत्ययः परः विधीयन्ते इत्युक्ते प्रकृतेः अनन्तरं विधीयन्ते सः अपि अधिकारः अस्ति अतः अधिकारसहितं सूत्रं नी आप् प्रातिपदिकात् परः प्रत्ययः वस्तुतः परश्च इति नावश्यकं प्रातिपदिकात् इति पञ्चमी अस्ति पञ्चम्यन्तेन एव अनन्तरं प्रत्ययः विधीयते इति अर्थः स्पष्टीभवति परन्तु तत्र परश्च इति अधिकारः अपि अस्ति नी आप् प्रातिपदिकात् परः अत्र अस्मिन् अधिकारे उक्तः प्रत्ययः विधीयते इदानीं पश्यामः नी इत्युक्ते किम् आप् इत्युक्ते किम् यथा मया पूर्वम् उक्तं नी इत्यनेन नी प्रत्ययाः इत्युक्ते ङीप् ङीष् ङीन् इति त्रयः प्रत्ययाः परन्तु अत्र शब्दस्वरूपम् इति शब्दस्य अभ्याहारं कृत्वा तदन्तविधिः अस्ति इत्युक्ते ङी इत्यस्मात् प्रत्ययात् अनन्तरम् इत्युक्ते ङी प्रत्ययान्त शब्दात् अनन्तरम् एकस्मात् प्रत्यादनन्तरं तु अपरः प्रत्ययः न सम्भवति अत्र सुप्रत्ययः प्रातिपदिकेभ्यः विधीयन्ते तथा च ङी इत्येतेभ्यः इत्युक्ते ङी प्रत्ययान्तशब्देभ्यः अतः अत्र तदन्तविधिः अस्ति ङी प्रत्ययान्तशब्देभ्यः एते प्रत्ययाः इत्युक्ते अस्मिन् अधिकारे उक्ताः प्रत्ययाः विधीयन्ते केवलं सुप्रत्ययानां चर्चा नास्ति अत्र ज्ञाप् प्रातिपदिकात् अस्मिन् अधिकारे विद्यमानाः प्रत्ययाः इत्युक्ते स्वा सु औजस् इत्येते प्रत्ययाः तदनन्तरं च स्त्री प्रत्ययाः तदनन्तरं च तद्धितप्रत्ययाः एते सर्वेपि प्रत्ययाः ज्ञाप् प्रातिपदिकात् इत्यस्मिन् अधिकारे वर्तन्ते एतेषां सर्वेषां प्रत्ययानां प्रयोगः कथं भवति तस्य अयं सामान्यः नियमः उक्तः अस्ति कः अयं नियमः अस्मिन् अधिकारे विद्यमानाः प्रत्ययाः ण्यन्तात् विधीयन्ते आबन्तात् विधीयन्ते प्रातिपदिकान्तात् च विधीयन्ते अतः ङी इत्युक्ते ङी प्रत्ययाः अत्र तदन्तविधिः ण्यन्तात् विधीयन्ते इति आशयः ङी प्रत्ययान्तशब्दात् ङीष् प्रत्ययान्तशब्दात् ङीन् प्रत्ययान्तशब्दात् अनेनैव प्रकारेण आप इत्यत्रापि तदन्तविधिः आबन्तात् विधीयन्ते इति आशयः टाप् प्रत्ययान्तशब्दात् डाप् प्रत्ययान्तशब्दात् चाप् प्रत्ययान्तशब्दात् तृतीयं प्रातिपदिकात् इदं तु सुस्पष्टं तत्र स्पष्टीकरणं नावश्यकम् अतः अत्र आहत्य सूत्रार्थः सम्पूर्णरूपेण कथं जातः इतः अग्रे पञ्चमाध्यायस्य समाप्तिपर्यन्तं ये प्रत्ययाः वक्ष्यन्ते ते कस्मात् कस्मात् भवन्ति ण्यन्तात् भवन्ति
आबन्तात् भवन्ति तथा च प्रातिपदिकान्तात् अपि भवन्ति। ज्ञन्तात् इत्यनेन त्रयः स्त्रीप्रत्ययाः परिगणिताः, आबन्तात् इत्यनेन अन्ये त्रयः स्त्रीप्रत्ययाः परिगणिताः, अनेन प्रकारेण षट् स्त्रीप्रत्ययाः परिगणिताः, आहत्य दश स्त्रीप्रत्ययाः। चत्वारः स्त्रीप्रत्ययाः अत्र अस्मिन् अधिकारसूत्रे न परिगणिताः, केवलं षट् प्रत्ययाः परिगणिताः। तथा च तदनन्तरं प्रातिपदिकात् इति शब्दः स्थापितः। अतः आहत्य सम्पूर्णरूपेण अन्वयं कृत्वा कः अर्थः? इत अग्रे पंचमाध्याय समाप्ति पर्यन्तं ये प्रत्ययाः वक्ष्यन्ते ते सर्वे ण्यन्तात् आबन्तात् तथा च प्रातिपदिकात् विधीयन्ते इति आशयः। किमुदाहरणं? स्वौजस् इति सूत्रेण उक्तः सु इति प्रत्ययः ण्यन्तात् विधीयते। गौरी प्लस सु बिकम्स गौरी। आबन्तात् विधीयते। बाला प्लस सु बिकम्स बाला। प्रातिपदिकात् विधीयते। बाल प्लस सु बिकम्स बालः। अनेन प्रकारेण अस्मिन् अधिकारे उक्ताः प्रत्ययाः ण्यन्तेभ्यः विधीयन्ते, आबन्तेभ्यः विधीयन्ते, प्रातिपदिकेभ्यः च विधीयन्ते। तत्र कः विशेषः ज्ञेयः अवगन्तव्यः? यद्यपि अत्र अस्मिन् अधिकारसूत्रे ज्ञन्तात् प्रत्ययः, आबन्तात् प्रत्ययः, प्रातिपदिकात् प्रत्ययः इति सामान्यरूपेण विधानं कृतमस्ति, तथापि इदं विधानं प्रत्येकं प्रत्ययस्य विषये पृथक् पृथक् रूपेण न स्वीकर्तव्यम्। इत्युक्ते अस्मिन् अधिकारे ये केपि 320 इत्येताः प्रत्ययाः अस्मिन् अधिकारे सर्वत्र उक्ताः सन्ति, all these 320 are not applicable to every ज्ञन्त, every आबन्त and every प्रातिपदिक। प्रत्येकं प्रत्ययः प्रत्येकस्मात् ण्यन्तात् आबन्तात् प्रातिपदिकात् विधीयते इति अत्र आशयः नास्ति। प्रत्येकं प्रत्ययः कस्माच्चित् ण्यन्तात् अथवा और कस्माच्चित् आबन्तात् और कस्माच्चित् प्रातिपदिकात् विधीयते इति अत्र आशयः वर्तते। अतः अत्र प्रत्येकं प्रत्ययस्य कुत्रचित् प्रयोगः सम्भवति, ण्यन्तात् सम्भवति, आबन्तात् सम्भवति, प्रातिपदिकात् वा सम्भवति इति आशयः। तत्र परिगणनं कुर्मः। सुप् प्रत्ययाः एकेनैव सूत्रेण दत्ताः सन्ति। एते सुप् प्रत्ययाः एते तु प्रायेण सर्वेभ्यः ण्यन्तेभ्यः, सर्वेभ्यः आबन्तेभ्यः, सर्वेभ्यः प्रातिपदिकेभ्यः च विधीयन्ते। प्रायेण 99.9999% केसेस्। परंतु तत्रापि केभ्यश्चन शब्देभ्यः केवलम् एकवचनसंज्ञकप्रत्ययाः एव विधीयन्ते। अतः सर्वेषु प्रत्ययाः न विधीयन्ते। एक इति शब्दात् केवलम् एकवचनस्य प्रत्ययः। केभ्यश्चन शब्देभ्यः द्विवचनसंज्ञकप्रत्ययाः एव विधीयन्ते। द्वि इति अस्ति, जम्पति इति अस्ति, दम्पति इति अस्ति। एते नित्यद्विवचनान्त शब्दाः। एतेभ्यः केवलं द्विवचनस्य प्रत्ययाः विधीयन्ते। केभ्यश्चन शब्देभ्यः केवलं बहुवचनसंज्ञकस्य प्रत्ययः विधीयन्ते। त्रि इति अस्ति, चतुर् अस्ति, पञ्च अस्ति, कति अस्ति, अप वाटर अप इति अस्ति, केवलं बहुवचनसंज्ञकप्रत्ययः विधीयन्ते। अतः सर्वेभ्यः प्रातिपदिकेभ्यः सर्वे अपि एकविंशतिः प्रत्ययाः विधीयन्ते इति नावश्यकम्। केचन सुप्रत्ययाः कुत्रचित् न विधीयन्ते। केभ्यश्चन शब्देभ्यः सम्बोधनस्य प्रत्ययः न विधीयन्ते, केवलं प्रथमातः सप्तमी इत्येते प्रत्ययाः एव विधीयन्ते, सम्बोधनप्रथमायाः प्रत्ययाः न विधीयन्ते। अनेन प्रकारेण तत्र केचन अपवादाः सन्ति, परन्तु प्रायेण सर्वेभ्यः प्रातिपदिकेभ्यः, सर्वेभ्यः ण्यन्तेभ्यः, सर्वेभ्यः आबन्तेभ्यः च सर्वेपि सुप्रत्ययाः विधीयन्ते इति सामान्यरूपेण वक्तुं शक्यम्। स्त्री प्रत्ययान्त शब्द स्त्री प्रत्ययानां विषये तथा नास्ति। सुप्रत्ययेभ्यः अनन्तरम् आगच्छन्ति स्त्री प्रत्ययः। स्त्री प्रत्ययः केवलं विशिष्टेभ्यः प्रातिपदिकेभ्यः एव विधीयन्ते, सर्वेभ्यः न। यथा पितृ इति शब्दः अस्ति, तस्मात् स्त्री प्रत्ययः न सम्भवति। वृक्ष इति शब्दः अस्ति, तस्मात् स्त्री प्रत्ययः न सम्भवति। केवलं विशिष्टेभ्यः प्रातिपदिकेभ्यः एते स्त्री प्रत्ययाः विधीयन्ते। ङेव प्लस् ङीप् देवी। बहुभ्यः प्रातिपदिकेभ्यः स्त्री प्रत्ययाः न विधीयन्ते। ण्यन्तेभ्यः तु स्त्री प्रत्ययाः नैव विधीयन्ते। यदि मूलरूपेण एव स्त्री प्रत्ययः अस्ति तस्य उपरि पुनः स्त्री प्रत्ययः न सम्भवति। आबन्तेभ्यः अपि स्त्री प्रत्ययः न विधीयन्ते। अतः स्त्री प्रत्ययानां यः अधिकारः, तत्र उक्ताः प्रत्ययाः ण्यन्तात् न विधीयन्ते, आबन्तात् न विधीयन्ते, प्रातिपदिकात् तु केभ्यश्चन प्रातिपदिकेभ्यः एव विधीयन्ते। पुनरेकवारं वदामि, सुप्रत्ययाः ण्यन्तात् अपि विधीयन्ते, आबन्तात् अपि विधीयन्ते, प्रातिपदिकात् अपि विधीयन्ते। परन्तु स्त्री प्रत्ययाः
केवलं प्रातिपदिकात् विधीयन्ते। अग्रे सन्ति तद्धितप्रत्ययाः। तद्धितप्रत्ययाः विशिष्टेभ्यः प्रातिपदिकेभ्यः, विशिष्टेभ्यः ण्यन्तेभ्यः, विशिष्टेभ्यः आबन्तेभ्यः विधीयन्ते। One of the most complex and intricate adhikaras of Ashtadhyayi, more than 1000 sutras in Ashtadhyayi, more than 25% of the sutras are only for Tadhita Pratyas because of this kind of complexity. केवलं विशिष्टेभ्यः प्रत्यय प्रातिपदिकेभ्यः, यथा रघु इत्यस्मात् अण् प्रत्यये कृते राघव इति भवति, परंतु दशरथ इत्यस्मात् अण् प्रत्ययः न संभवति। दशरथ इत्यस्मात् इय प्रत्यये कृते दाशरथि इति संभवति, परंतु कौसल्या इत्यस्मात् अण् अपि न संभवति, इय अपि न संभवति। कौसल्या इत्यस्मात् ढक् प्रत्यये कृते कौसल्ये इति संभवति। सुमित्रा इत्यस्मात् ढक् न संभवति, सुमित्रा इत्यस्मात् इय। अतः सुमित्रा इत्यस्मात् इय प्रत्यये कृते सौमित्रि इति संभवति। अनेन प्रकारेण बहु क्लिष्टः विषयः, परन्तु अत्र किम् अस्माभिः अवगन्तव्यमिति चेत् केभ्यश्चन प्रातिपदिकेभ्यः, केभ्यश्चन ण्यन्तेभ्यः, केभ्यश्चन आबन्तेभ्यः विशिष्टाः तद्धितप्रत्ययाः विधीयन्ते। अनेन प्रकारेण सुप्रत्ययः सर्वेभ्यः ण्यन्तेभ्यः, सर्वेभ्यः आबन्तेभ्यः, सर्वेभ्यः प्रातिपदिकेभ्यः। स्त्री प्रत्ययान्त शब्दाः केवलं विशिष्टेभ्यः प्रातिपदिकेभ्यः, तद्धित प्रत्ययान्त स्त्री प्रत्ययाः केवलं विशिष्टेभ्यः प्रातिपदिकेभ्यः, त्रिप्रत्ययाः तु विशिष्टेभ्यः प्रातिपदिकेभ्यः, विशिष्टेभ्यः ण्यन्तेभ्यः, विशिष्टेभ्यः आबन्तेभ्यः च विधीयन्ते। प्रश्नः अस्ति वा? रत्नाकर महोदय। Namaste, Acharya. Two primary questions, probably very basic questions. Whatever pratyaya vidhi is there, they all take place under tadanta vidhi only, no? Is that right, my understanding? So this is actually a very good and a complex question. There is a paribhasha around it. We will not go in those details because the answer to this question is not really needed in anywhere in our course at the moment. Wherever there is a Tadanta Vidhi, I'll just explicitly explain it on the website. Ah, Okay. and as I listen to the lecture, two three pratyas do not go like consecutively. Is that so? Uh, again, that's a very good question and it's a little bit complex. I'm not going to answer that. We'll learn about that question in the next module when we talk about Stri Prakaranam. But the short answer is there are situations where you can see two pratyas consecutive. But let's not go in that. Okay. We'll talk Thank about you. that in the next module. Thanks Any so much. further question? Huh? Any further questions? So actually there is one question that I'm expecting you all to ask. If you don't ask, I'm going to thoroughly skip the next slide and it's going to be for your self-study. If you have been listening carefully, there must be one question that you should be asking. Vidyaji. I don't know if this is one you're expecting, Mahodaya, but in my mind, भवान् उक्तवान् किल तत्र ञाप् इति ञबन्ताः आप्रत्यान्तानां कृते तत्र तेभ्यः श्रीप्रत्ययाः न विधीयन्ते इति तर्हि ञप् आप् एतेषां स्त्रीप्रत्ययः इति नाम नास्ति वा? न नी प्रत्यय इत्युक्ते नी नीष् गिन् इति प्रत्ययः, तथा च टाब्डाप् इति प्रत्ययः। एते प्रत्ययाः स्वयं स्त्रीप्रत्ययाः सन्ति। किमर्थमिति चेत् स्त्रियाम् इति अधिकारे पाठिताः सन्ति, अधिकारे पाठिताः सन्ति, अतः तेषाम् इदं नाम दीयते। परन्तु अत्र ज्ञाप् प्रातिपदिकात् इति अधिकारेण किमुच्यते? अस्मिन् अधिकारे पाठिताः प्रत्ययाः कुत्र विधीयन्ते? ङी प्रत्ययाः इत्युक्ते ङन्ताः, ङीप् ङीष् ङीन् एते प्रत्ययाः, तथा च टाप् डाप् चाप् एते प्रत्ययाः ङन्तात् न विधीयन्ते। मूलरूपेण एव ङी प्रत्ययः अस्ति चेत् अनन्तरं किमर्थं पुनः ङी प्रत्ययः? अतः ङन्तात् न विधीयन्ते, आबन्तात् न विधीयन्ते, प्रातिपदिकात् एव विधीयन्ते। परन्तु एतेषां संज्ञा कुत्र भवति चेत् स्त्रियाम् इत्यस्मिन् अधिकारे भवति। स्पष्टं न स्पष्टं? किञ्चिदेव अवगच्छामि महोदय। तत्र नाम वदामि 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 ङाप् प्रातिपदिकात् इति अधिकारः अस्ति। अस्मिन् अधिकारे अनेन सूत्रेण 21 सुप्रत्ययः पाठ्यन्ते इति स्पष्टं। तदनन्तरं स्त्रियाम् इति अधिकारः, अस्मिन् अधिकारे ये प्रत्ययाः पाठ्यन्ते ते स्त्री सम्यक् प्रत्ययाः, स्त्री प्रत्यय सम्यकाः। अतः अत्र टाप् पाठ्यते,
अत्र ङीप् पाठ्यते। एते सर्वेपि स्त्रीसम्यक्प्रत्ययाः सन्ति इत्येव अत्र ज्ञेयम्। अस्तु अवगतम्? तदनन्तरं ज्ञाप् प्रातिपदिकात् इत्यस्मिन् सूत्रे प्रकृतेः स्वरूपम् उक्तमस्ति। प्रकृति कीदृशी भवेत्? प्रकृति ङीप् प्रत्ययान्ता भवेत्। नो चेत् यदा नदी इति अस्ति, नदी इति ङीप् प्रत्ययान्ता प्रकृतिः अस्ति। एवमेव कौसल्या इति चाप् प्रत्ययान्ता प्रकृतिः अस्ति। तत्र कौसल्या शब्दे विद्यमानः चाप् इति प्रत्ययः स्त्रियाम् अधिकारे पाठितः अस्ति, सः भिन्नः विषयः। परन्तु कौसल्या इति चाप् प्रत्ययान्ता प्रकृतिः अस्ति। अस्याः प्रकृतेः अग्रे ढक् प्रत्ययः विधीयते, कौसल्या प्लस ढक्। अयं ढक् प्रत्ययः आबन्तात् कृतः अस्ति। अतः तत्र ज्ञाप् प्रातिपदिकात् इत्यस्य अधिकारस्य अत्र प्रयोजनम्। अस्तु अस्तु, स्पष्टं न धन्यवादः। स्पष्टं? पुनरेकवारं श्रूयताम्। आम्। एनी अदर क्वेश्चन? So because there is no question, I'm not going to explain the next slide. I'm just going to quickly walk through that and then you go and read it on your own. So the question that the student asks is that you are continuously saying, and this kind of question is expected because, is expected if you study properly. So you are continuously telling us that प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य अपि ग्रहणम्। इत्युक्ते प्रातिपदिकात् ये प्रत्ययाः विधीयन्ते ते एव प्रत्ययाः प्रातिपदिकात् अनन्तरं स्त्रीप्रत्यये कृते तस्मादपि विधीयन्ते। अतः प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषां यदा स्वीकुर्मः तर्हि अत्र केवलं प्रातिपदिकात् इत्येव पर्याप्तं स्यात्। Why is explicit reference to me and aap done in this sutram? अनेन सूत्रेण किमुच्यते? ण्यन्तात् प्रत्ययः विधीयन्ते, आबन्तात् प्रत्ययः विधीयन्ते। इत्युक्ते कौसल्या इति ण्यन्त अस्ति, अस्मात् प्रत्ययः विधीयते। नो चेत् सारी, कौशल्य इति आबन्त अस्ति, अस्मात् प्रत्ययः विधीयते। नो चेत् नदी इति कश्चन ण्यन्तः अस्ति, तस्मात् कश्चन अन्यः प्रत्ययः विधीयते। अत्र एतादृशं किमर्थमुक्तं? प्रातिपदिकेभ्यः ये प्रत्ययाः ते एव यथा योग्यं तेभ्यः स्त्रीप्रत्यये कृते अपि अग्रे विधीयन्ते इति अस्माभिः लिङ्गविशिष्टपरिभाषया अधीतम्। अतः अस्याः परिभाषायाः स्वीकरणे, अस्याः परिभाषायाः उपस्थितौ ण्यन्ताद् भवन्ति, आबन्ताद् भवन्ति इति किमर्थमुक्तम्? किञ्च यदि वक्तव्यं तर्हि सर्वेपि प्रत्ययाः किमर्थं न उक्ताः? केवलं षट् प्रत्ययाः कथम्? अतः छात्रेण कः प्रश्नः पृच्छ्यते? प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषा अस्ति किल? अतः देव इति प्रातिपदिकेनैव देवी इत्यत्र इति ण्यन्तस्यापि ग्रहणं भवति। देवशब्दात् यथा सुप्रत्ययः तथैव देवी शब्दात् अपि सुप्रत्ययः। एवमेव आबन्तानां विषये अपि। तर्हि अत्र ञाप् इति शब्दः किमर्थं स्थापितः? अपि च केवलं ञाप् इति किमर्थं स्थापितः? 10 स्त्रीप्रत्ययाः सन्ति, सर्वेषां स्त्रीप्रत्ययानां योजनेन प्रातिपदिकाः एव सिद्ध्यन्ति। तर्हि इत्युक्ते स्त्रीप्रत्ययान्तशब्दाः, प्रातिपदिकाः इति अन्यः विषयः, स्त्रीप्रत्ययान्तशब्दाः एव सिद्ध्यन्ति। तर्हि 10 स्त्रीप्रत्ययाः किमर्थं न स्थापिताः? केवलं 6 किमर्थं स्थापिताः इति अत्र प्रश्नः। So read the slide deck and you will probably understand the meaning. There is actually nothing over here. There is a lot of complex discussion in the Vyakhyanas. Parantu ante nirnayah kaha iti cheta, your doubt is correct. Asmin sutre gnap iti grahanam anavashyakam asti. You do not need the gnap thing in the particular sutram. Only pratipatikat is sufficient. Atayeva Bhattoji Dikshitena Praudhamanoramayam ki muktam vastudastu gnapo grahanam mastu. There is no need to have a gnap in this sutram. Directly प्रातिपदिकात् किमर्थमिति चेत् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्। अतः प्रातिपदिकात् ये प्रत्ययाः ते एव ञन्तात् आबन्तात् च अग्रे भवितुम् अर्हन्ति इति अत्र अनेन सूत्रेण आशयः परिभाषया सह आशयः स्पष्टीभवति। अतः अत्र ञाप् इत्यस्य ग्रहणम् अस्मिन् सूत्रे नावश्यकम् इति एव अत्र निर्णयः व्याख्यानेषु दत्तः वर्तते।
Any questions? We have only completed half of the slide deck, and I will be finishing the entire slide deck. So if there are no questions, I'll run fast. अग्रिमं सूत्रमस्ति स्वौज समौचस् सु औजस् अम औचस् ताभ्यां भिस् ङेभ्यां म्यस् घसिभ्यां म्यस् घस् ओस् आम् ङि ओस् सुप् प्रातिपदिकात् परे स्वादयः प्रत्ययाः स्युः. सो एकविंशति स्वादयः प्रत्ययः. यू कैन रीड द अधिकार सहितं सूत्रम् एंड सो ऑन. किमपि नास्ति अत्र. ञन्तात् आबन्तात् प्रातिपदिकात् च, बिकॉज ञा प्रातिपदिकात् इति अधिकारः. वस्तुतस्तु ञन्तात् आबन्तात् इति आवश्यकं, परन्तु वदामः ञन्तात् आबन्तात् प्रातिपदिकात् च सु औजस् अम् औचस् इत्यादयः एकविंशतिः प्रत्ययाः विधीयन्ते. तत्र उदाहरणानि अपि वक्तुं शक्नुमः. ञन्तात् इत्यस्य उदाहरणानि दत्तानि सन्ति. आबन्तात् प्रातिपदिकात् यू कैन क्रिएट योर ओन एग्जांपल्स आल्सो. जस्ट अप्लाई द गिवन आप प्रत्यय followed by apply any of the sup pratyay and show the example, show the final form. अनेन प्रकारेण अत्र उदाहरणानि अपि दत्तानि सन्ति. How is this sutram created? Idam sutram samahara dvandva samasena nirmitam. Su, au, jas and so on are individual padas. You do the sandhi. Su plus au becomes swau. So yanadesha, out plus shashtoti, shas plus tashtu nashtu, bhyam plus bis monuswaraha vapadantasya, am plus ni, same thing, monuswara vapadantasya, and so on. So all of you are now hopefully expert in all this material. इत्सम्यकवर्णाः एतेषु प्रत्ययेषु I have already mentioned सु प्रत्यय उकारः, ङसि प्रत्यय इकारः इत्सम्यकः, उपदेशे अजनुनासिक इति इत्संज्ञा, प्रतिज्ञानुनासिक्याः पाणिनीयाः. इदं मया पूर्वं पाठितमस्ति, परन्तु पुनरेकवारं स्मारयामि. पाणिनीयाः इत्युक्ते पाणिनीयव्याकरणस्य छात्राः. अनुनासिकत्वम् इत्युक्ते कः स्वरः अनुनासिकः अस्ति कः च नास्ति इति परम्परया जानन्ति. इत्युक्ते तेषाम् आचार्याः तान् प्रति उक्तवन्तः सु इत्यत्र उकारः इत्सम्यकः अस्ति, परन्तु सुप् इत्यत्र उकारः इत्सम्यकः नास्ति, इत्युक्ते अनुनासिकः नास्ति. एवमेव ङसि इत्यत्र इकारः अनुनासिकः अस्ति, ङि इत्यत्र इकारः अनुनासिकः नास्ति इति सर्वं लेखनात् न अवगम्यते, अपि तु परम्परया अवगम्यते. कः अर्थः इति चेत् केनचित् छात्रेण ङसि इति प्रत्ययः अनुनासिकचिह्नं विना लिखितः चेदपि दोषः नास्ति. केवलं ङसि इति लिख्यते चेदपि अत्र अनुनासिकचिह्नं नास्ति चेदपि ङसि प्रत्ययस्य इकारः इत्सम्यकः अस्ति वा न वा इत्युक्ते अनुनासिकः अस्ति उत न इति प्रश्नः मनसि न आगच्छेत्. अवश्यम् अयम् अनुनासिकः इत्युक्ते इत्सम्यकः अस्ति. चन्द्रबिन्दुः न दृश्यते चेदपि अनुनासिकः एव अस्ति. किमर्थमिति चेत् एतत् सर्वं परम्परया ज्ञायते. प्रतिज्ञानुनासिक्याः पाणिनीयाः इति अस्याः पङ्क्तेः अयम् आशयः. सो सु इत्यत्र उकारः, ङसि इत्यत्र इकारः, औट् सुप् जस् अम् शस् तत्र एते सर्वे विभक्ति प्रत्ययाः. अत्र न विभक्तौ तु स्मः इति मकारस्य सकारस्य इत्संज्ञा निषिध्यते. जस् इत्यत्र जकारः, टा इत्यत्र टकारः, शस् इत्यत्र टकारः. ऑल दिस यू शुड स्टडी ऑन योर ओन. ऑल दिस सूत्रास हैव ऑलरेडी बीन टॉट. सर्वेषाम् इत्सम्यकवर्णानां प्रक्रियायाः प्रारम्भे तस्य लोपः इत्यनेन लोपः भवति. अनेन प्रकारेण एते सर्वे सुप्रत्ययाः एतेषां सर्वेषां विभक्तिश्च इति सूत्रेण विभक्तिसंज्ञा भवति. तत् सूत्रम् अस्माभिः पूर्वं क्लास 24 इत्यत्र एव सूत्र नंबर 33 क्लास 24 इत्यत्र सूत्र नंबर 33 इत्यत्र अस्माभिः दृष्टमस्ति. अग्रे पश्यामः. प्रत्येकं गणे विद्यमानाः ये प्रत्ययाः त्रयः प्रत्ययाः ते क्रमेण एकवचन द्विवचन बहुवचन संज्ञकाः भवन्ति. तत् सूत्रमस्ति सुपः 14103 14103 सुपः इति सूत्रम्. अत्र एते सर्वे अनुवृत्तिरूपेण शब्दाः आगच्छन्ति. त्रीणि त्रीणि एकवचन द्विवचन बहुवचनानि एकशः इत्येतं सर्वम् अनुवृत्तिरूपेण वर्तते. केवलं सुपः इति एव प्रत्यक्षं सूत्रम्. अतः सुपः इति सूत्रं त्रीणि त्रीणि एकवचन द्विवचन बहुवचनानि एकशः इति सर्वम् अनुवृत्तिरूपेण वर्तते. अतः अनुवृत्तिसहितं सूत्रं सुपः त्रीणि त्रीणि एकशः. एकशः इज 1 by 1. त्रीणि त्रीणि इत्युक्ते सुप्रत्ययानां ये त्रिकाः कृताः सन्ति. सु औजस् इति एकं त्रिकम्, अम् औक्षस् इति अपरं त्रिकम्,
एते त्रीणि त्रीणि एकशः क्रमेण इत्युक्ते तस्मिन् गणे क्रमेण एकवचन द्विवचन बहुवचन सम्यकाः प्रत्ययाः भवन्ति। अतः सुप्रत्ययानां त्रयाणां समूहं कृत्वा प्रत्येकस्मिन् समूहे विद्यमानाः प्रत्ययाः क्रमेण एकवचन द्विवचन बहुवचन सम्यकाः भवन्ति इति अत्र अस्य सूत्रस्य आशयः। यथा सु इति एकवचनम्, औ इति द्विवचनं, जस् इति बहुवचनम्, अनेन प्रकारेण अत्र परिगणनम् अस्माभिः क्रियते। कश्चन सूत्रविशेषः अत्र त्रीणि त्रीणि इति अनुवृत्तिरूपेण स्वीक्रियते। त्रीणि त्रीणि इत्यत्र द्वित्वं कृतमस्ति। जस्ट लाइक वी से 3 पीपल गो इत्युक्ते त्रयः गच्छन्ति, पुनः त्रयः गच्छन्ति, पुनः त्रयः गच्छन्ति। अतः द्वित्वम् अत्र पौनःपुन्यार्थं वीप्सायां टू इंडिकेट रिपीटिशन इत्यर्थम् अत्र द्वित्वं क्रियते। बहुभिः उदाहरणानि सन्ति, मया पूर्वमपि उक्तानि सन्ति। मेघदूते अपि अस्ति मन्दं मन्दं नुदति पवनः। सो अगेन एंड अगेन और रिपीटेड गृहं गृहं छात्राः पठन्ति, प्रत्येकं गृहे छात्राः पठन्ति इति आशयः। सो रिपीटिशन और डूइंग द सेम थिंग अगेन एंड अगेन फॉर मल्टीपल एंटिटीज। अतः त्रयाणां प्रथमः समूहः तत्र एकवचन द्विवचन बहुवचनं, पुनः त्रयाणां समूहः एकवचन द्विवचन बहुवचनम्। अनेन प्रकारेण त्रीणि त्रीणि त्रयाणां समूहस्य एताः संज्ञाः भवन्ति इति आशयः। विभक्तिश्च इत्यनेन एते विभक्तिसंज्ञकाः, तेषां प्रथमा द्वितीया इत्यादि नामानि सन्ति। तेषु एव गणेषु अग्रे अत्र विभाजनं कृतम् अस्ति सुपः इति सूत्रेण। अग्रिमं सूत्रं द्विएकयोर्द्विवचनैकवचने। आई हैव ब्रीफली एक्सप्लेन्ड इट। द्विएकयोः द्विवचन एकवचने विशिष्टवचनसम्यकः प्रत्ययः कुत्र प्रयोक्तव्यः? सो द्विएकयोः द्वित्वस्य इत्युक्ते द्विसंख्यकस्य निर्देशार्थं पदार्थद्वयं भवेत् तत्र तत्र द्विवचनसम्यकः प्रत्ययः, एकत्वस्य निर्देशार्थम् एकवचनसम्यकः प्रत्ययः। अतः द्विसंख्यकस्य निर्देशार्थं द्विवचनसम्यकप्रत्ययः, एकसंख्यकस्य निर्देशार्थम् एकवचनसंख्यकप्रत्ययः प्रयोक्तव्यः। सो राम प्लस औ रामौ इत्युक्ते द्विसंख्यक राम पदार्थः, टू रामास् आर देयर, अतः रामौ। राम प्लस सुरामः एकः एव रामः अस्ति इति आशयः। राम प्लस लक्ष्मण तत्रापि संख्याद्वयमस्ति, प्लस औ रामलक्ष्मणौ अत्र द्विसंख्यक द्वन्द्व पदार्थः। So the unit called Rama Lakshmana has two numbers, which means not the double unit, but एकः रामः एकः लक्ष्मणः। अतः राम लक्ष्मण इति द्वन्द्व इत्युक्ते तत्र विद्यमानं प्रत्येकम् एकम् एकम् आहत्य द्विसंख्यकः अयं पदार्थः। अनेन प्रकारेण एकः अस्ति चेत् केवलं राम इत्यस्मात् औ प्रत्ययः क्रियते चेत् द्वौ रामौ, केवलं लक्ष्मण इत्यस्मात् औ प्रत्ययः क्रियते चेत् द्वौ लक्ष्मणौ। परन्तु राम प्लस लक्ष्मण इत्यस्मात् औ प्रत्ययः क्रियते चेत् द्वौ रामौ द्वौ लक्ष्मणौ इति न, अपि तु एकः रामः एकः लक्ष्मणः आहत्य तस्य समूहस्य द्विवारम् इत्युक्ते तत्र विद्यमानाः अवयवाः आहत्य द्वौ अवयवौ भवेताम् इति आशयः। अनेनैव प्रकारेण बहुषु बहुवचनं सरलं सूत्रं बहुत्वस्य इत्युक्ते द्वि अधिकस्य। अंडरस्टैंड द डिफरेंस। अनेक मीन्स टू और मोर, न एक इज अनेक, टू और मोर। बहु इज थ्री और मोर। सो द्वयोः निर्देशार्थं बहु इति शब्दः न प्रयुज्यते, परन्तु द्वयोः निर्देशार्थम् अनेक इति शब्दः प्रयुज्यते। मम गृहे अनेके अभ्यागताः आगताः, ओन्ली इफ टू गेस्ट्स आर कम अनेके आगता इति वक्तुं शक्यते, परन्तु बहवः आगता इत्युक्ते त्रयः उत अधिकाः। अतः बहुत्वस्य निर्देशार्थम् अत्र बहुवचनस्य प्रत्ययाः भवन्ति। राम प्लस जस रामाः बहुसंख्यक राम पदार्थः, राम प्लस लक्ष्मण प्लस भरत प्लस जस राम लक्ष्मण भरताः बहुसंख्यकः राम लक्ष्मण भरत द्वन्द्व पदार्थः। तत्र प्रत्येकं पदार्थस्य संख्या अनिर्दिष्टा अस्ति। यू कैन हैव 1 राम 5 लक्ष्मण 7 भरतास्, टोटल मस्ट बी 3 और मोर। यथा पूर्वं राम लक्ष्मण इत्यत्र टोटल मस्ट बी 2 and here total must be 3 or more. प्रत्येकं पदार्थस्य संख्या निर्दिष्टा अस्ति। देव प्लस असुर जस देवासुराः, अत्र समूहे केवलं द्वौ पदार्थौ, परन्तु बहुवचनं कृतं। कः अर्थः? आहत्य त्रयः उत अधिकाः भवेयुः। तत्र पञ्चदेवाः सप्त असुराः इति कथञ्चित् भवितुम् अर्हति, परन्तु आहत्य बहुसंख्यकः तत्र गणः भवेत्।
अतः तत्रस्थं प्रत्येकं पदार्थस्य संख्या अनिर्दिष्टा, परन्तु आहत्य उत्त्रयः उत अधिकाः पदार्थाः तत्र आवश्यकाः। एंड एज आई हैव एक्सप्लेन्ड, बहु इत्युक्ते त्रयः अथवा अधिकाः, अनेक इत्युक्ते द्वौ अथवा अधिकाः। सो अनेक वर्सेस बहु, देयर इज अ स्लाइट डिफरेंस। एनी क्वेश्चंस? Now, what I taught till this point was very easy. I know it's already 1 hour 10 minutes, but next 20 to 30 minutes are going to be really crucial. Completely new stuff. Most of you have not heard it. I will go slow, but please pay attention. Any point in time there is a question, raise your hand. इदानीम् अस्माभिः एते एकविंशतिः सुप् प्रत्ययाः दृष्टाः, तेषां बहुवचनं द्विवचनम् एकवचनं संज्ञाः प्रथमा द्वितीया इति सर्वम् अधीतम्। इदानीम् एतेषां सुप् प्रत्ययानां काश्चन विशिष्टाः संज्ञाः सुबन्तप्रक्रियायाः साहाय्यार्थं दत्ताः सन्ति। एताः संज्ञाः काः काः तदस्माभिः इदानीम् अध्येतव्यम्। प्लीज पे अटेंशन। द फर्स्ट संज्ञा, तत्र प्रथमा संज्ञा विद्यते सर्वनामस्थानम् इति। नॉट टू बी कंफ्यूज्ड विथ सर्वनाम। तद एतद इदम आर ऑल सर्वनामाज, nothing to do with sarvanama sthanam. Like gulab jamun has nothing to do with gulab and pineapple has nothing to do with apple. In the same way, sarvanama sthanam has nothing to do with sarvanama. सर्वनाम स्थानम इज अ टर्म फॉर प्रत्ययाज। सर्वनाम इति तु प्रातिपदिकस्य संज्ञा अस्ति। तद इति सर्वनाम, एतत् इति सर्वनाम, सा भिन्ना विषया। सर्वनाम स्थानम इति प्रत्ययस्य संज्ञा अस्ति। कस्य प्रत्ययस्य संज्ञा अस्ति? इदानीं ध्यानं दत्वा शृण्वन्तु। तत्र एकं सूत्रं वर्तते, षि सर्वनाम स्थानम इति। अस्य सूत्रस्य अर्थः एषः अस्ति। नपुंसकलिंग शब्दात् फल, वारी, मधु, जगत एते सर्वे नपुंसकलिंग शब्दाः। नपुंसकलिंग शब्दात् जस् तथा शस् इत्युक्ते प्रथमा बहुवचनं तथा च द्वितीया बहुवचनं, एते प्रत्ययाः यदा विधीयन्ते, एतौ प्रत्ययौ यदा विधीयते, तदा एतयोः प्रत्यययोः जश्शसोः षि इति सूत्रेण नित्यं षि आदेशः भवति। You take any napumsakalinga word, and if you add a jas pratyaya to it, or if you add a shas pratyaya to it, in the very first step, the sutram jashasoho shihi 7:120 jashasoho shihi अनेन सूत्रेण जस् प्रत्ययस्य शि आदेशः भवति, शस् प्रत्ययस्य शि आदेशः भवति। अत्र प्रत्येकं नपुंसकलिंगस्य विषये, नॉट अ सिंगल एक्सेप्शन। यदि नपुंसकलिंग शब्दः तत्र वर्तते, तस्मात् विहितस्य जस् प्रत्ययस्य षि आदेशः, शस् प्रत्ययस्य षि आदेशः, दिस षि आदेश is called सर्वनाम स्थान। So what is a sarvanama sthana? Sarvanama sthana is the special shi adesha given to jas and shas pratyaya when attached to a napumsakalinga word. When jas and shas are attached to pullinga or strilinga, she is not going to happen. The adesha does not come in the picture. Jas shasoho shihi is the sutram only for napumsakalinga. नपुंसकलिंग शब्दात् विहितस्य जस् प्रत्ययस्य षि आदेशः, शस् प्रत्ययस्य च षि आदेशः, अयम् आदेशः सर्वनाम स्थानं नाम्ना ज्ञायते। Just is not called sarvanama sthana. I mean, you can assume it's called sarvanama sthana for all practical purposes, but the sarvanama sthana term is given only when shi adesha comes. Actually, it is very simple. Just will always get converted to shi. So यदि नपुंसकलिंग शब्दः अस्ति, तस्मादनन्तरं जस् प्रत्ययः अस्ति, नित्यं तत्र षि आदेशः भवति, सः षि सर्वनामस्थानं नाम्ना ज्ञायते, सर्वनामस्थानसंज्ञकः अस्ति। अतः सामान्यरूपेण इदं वक्तुं शक्नुमः, फलशब्दात् विहितः जस् प्रत्ययः एव सर्वनामसंज्ञकः इति रफ्ली वक्तुं शक्यते, परन्तु मूलरूपेण किमस्ति? सर्वनाम लेट मी रिपीट दिस। नपुंसकलिंग शब्दात् विहितः जस् प्रत्ययः सर्वनाम स्थान संज्ञकः इति प्रायेण वक्तुं शक्यते,
परन्तु तत्र शास्त्ररूपेण वक्तव्यं चेत् किं वक्तव्यं? नपुंसकलिङ्गात् विहितस्य जस् प्रत्ययस्य शि आदेशे कृते सः शि आदेशः सर्वनामस्थानसंज्ञकः इति अत्र आशयः। पुनरेकवारं वदामि, नपुंसकलिङ्गशब्दात् विहितयोः जस् शस् एतयोः प्रत्ययोः जश्शसोः शिः इति सूत्रेण नित्यं शि आदेशः भवति। अयं शि आदेशः सर्वनामस्थानं नाम्ना ज्ञायते। I just want to give a what you say warning. While speaking, unknowingly, if I pronounce this word as Sarvanama instead of Sarvanama Sthana, it is completely slip of tongue, and I am always referring to Sarvanama Sthana. We are not talking about Sarvanama at all. Somehow, while speaking by a slip of tongue, I might pronounce it as Sarvanama, which is an error on my part. Assume it is Sarvanama Sthana. सो शि इति आदेशः भवति। अयं शि इति आदेशः सर्वनामस्थानं नाम्ना ज्ञायते। फल प्लस शि इत्यत्र शि इति सर्वनामस्थानम्। This whole story is applicable only to Napumsakalinga. What about Pullinga? What about Strilinga? तत्र नियमः सरलः एव अस्ति। पुल्लिंग शब्दात् तथा च स्त्रीलिंग शब्दात् विहिताः सु औ जस् अम् औट् फर्स्ट 5 प्रत्ययस्। पुल्लिंग शब्दात् विहिताः स्त्रीलिंग शब्दात् विहिताः प्रारंभिकाः 5 प्रत्ययाः सर्वनामस्थानं नाम्ना ज्ञायन्ते। So here there is no concept of adesha. Su pratyay might get some adesha, au might get adesha, just might or might not get adesha. We don't have to worry about the adesha. मूलरूपेण विद्यमानः प्रत्ययः एव सर्वनामस्थान प्रत्ययः अस्ति। नपुंसकलिङ्गस्य सन्दर्भे किं भवति? शी इति आदेशः सर्वनामसंज्ञकः सर्वनामस्थानसंज्ञकः अस्ति। परन्तु पुल्लिङ्गे स्त्रीलिङ्गे किमस्ति? सु औ जस् अम् औट् एते प्रत्ययाः एव सर्वनामस्थानसंज्ञकाः सन्ति। भवत् प्लस औ इत्यत्र औ इति सर्वनामस्थानसंज्ञकः। दिस इज प्रथमा द्विवचनम्। मातृ प्लस जस इत्यत्र जस इति सर्वनामस्थानसंज्ञक शब्दः प्रत्ययः। इट इज प्रथमा बहुवचनम् and so on. The interesting point comes when you have a word which can be used in multiple lingas. सो यह शब्दः भिन्नेषु लिङ्गेषु प्रयोक्तुं शक्यः। तत्र लिङ्गस्य आधारेण सर्वनामस्थानसंज्ञाः निर्णीयते। सर्वनामसंज्ञायाः निर्णयः करणीयः। सर्वनामसंज्ञा निर्णीयते। सो इफ यू टेक धातृ, धातृ इति शब्दः पुल्लिङ्गे अपि अस्ति स्त्रीलिङ्गे अपि अस्ति नपुंसकलिङ्गे अपि अस्ति। पुल्लिङ्गे नपुंसकलिङ्गे च। तत्र पुल्लिङ्गवाची धातृशब्दः तस्मात् सुप्रत्यये कृते सः सुप्रत्ययः सर्वनामस्थानसंज्ञकः। किमर्थमिति चेत् पुल्लिङ्गात् विहितः। परन्तु धातृ यः नपुंसकलिङ्ग शब्दः तस्मात् सुप्रत्यये कृते सः सुप्रत्ययः सर्वनामस्थानसंज्ञकः नास्ति। किमर्थमिति चेत् सः नपुंसकलिङ्गात् विहितः। नपुंसकलिङ्गस्य सन्दर्भेण किं? केवलं जस तथा शस इत्येतयोः शी इति आदेशे कृते सः शी इति सर्वनामस्थानसंज्ञकः नपुंसकलिङ्गस्य विषये। पुल्लिङ्ग स्त्रीलिङ्गस्य विषये तु सु औ जस् अम् औट् एते 5 सर्वनामस्थानसंज्ञक प्रत्ययाः। अनेन प्रकारेण पुल्लिङ्ग स्त्रीलिङ्गयोः एका व्याख्या, नपुंसकलिङ्गे च अपरा व्याख्या। एतादृशं सर्वनामस्थानम् इति संज्ञायाः व्याख्याद्वयम् उक्तम् अस्ति। 1142 शि सर्वनामस्थानं, 1143 सुडनपुंसकस्य। And one point again to remember, सर्वनामस्थानम् इति प्रत्ययस्य संज्ञा अस्ति, प्रातिपदिकस्य संज्ञा न अस्ति। हाँ, somebody is giving a good example. सर्व इति शब्दः अपि तादृशः एव। सर्व प्लस सु इत्यत्र पुल्लिङ्गः सर्वशब्दः अस्ति चेत् अयं सर्वनामस्थानं। परन्तु अयं सर्वनामस्थानसंज्ञकः। परन्तु सर्व प्लस सु इत्यत्र सर्व इति नपुंसकलिङ्गः अस्ति चेत् सर्वनामस्थानसंज्ञकः नास्ति। सर्व प्लस सु इत्यत्र स्त्रीलिङ्गे आदौ टाप् प्रत्ययः, सर्वा प्लस सु इति अस्ति चेत् सु सर्वनामस्थानसंज्ञकः अवश्यम् अस्ति। The funny thing is this, सर्व प्लस शस इत्यत्र पुल्लिङ्गवाचकः सर्वशब्दः अस्ति चेत् शस् इत्यस्य सर्वनामस्थानसंज्ञा नास्ति।
नपुंसकलिङ्गवाचकः सर्वशब्दः अस्ति चेत् शस् प्रत्ययस्य शी आदेशः भवति, तस्य सर्वनामस्थानसंज्ञा अस्ति। परन्तु केवलं शस् प्रत्ययस्य सर्वनामसंज्ञा सामान्यरूपेण न स्वीक्रियते, तादृशं वदामश्चेत् विशेषः दोषः नास्ति। सो सर्व नपुंसकलिङ्गात् विहितस्य शस् प्रत्ययस्य नित्यमेव शी आदेशः भवति। So it is like saying I will study after food or before food. Eventually you have to study. So you study can be said as a valid sentence. The only point is whether it is after food or before food. Exactly like this. There will be sarvanama sthana samya. The only question is whether you do it after the adesha or before the adesha. The sutra says do it after the adesha. There is no particular reason. You can do it before the adesha also, but sutra says after the adesha. So shas ityase shi adeshe krute tasya sarvanamasthanam iti samnya bhavati. Tat napumsakalinge pullinga strilingayoho tu su au jas am out ityeteshameva sarvanamasthanam iti samnya asti. Pratyayasya samnya asti. The samnya is not on the pratipadika. We are not saying phala or bhavat or matru or dhatru. These are not sarvanamasthanam. Similarly, we are not talking about subanta. We are not talking about phalani or not bhavantau or not mataraha. We are saying the pratyaya is a sarvanamasthana. We are talking about the pratyayanam samnya. So this is one samnya, sarvanamasthana. The second samnya that I am going to teach is very simple, sambuddhi. Not to be confused with sambodhana, sambuddhi. What is sambuddhi? प्रथमा एकवचनस्य सुप्रत्ययः यदा संबोधनस्य निर्देशार्थं प्रयुज्यते तदा तस्य प्रत्ययस्य संबुद्धिः इति संज्ञा भवति. So the prathama ekvachana pratyaya only, not dvivachanam and not bahuvachanam. केवलं प्रथमा एकवचनस्य प्रत्ययः यदा संबोधनस्य निर्देशार्थं प्रयुज्यते तदा तस्य संबुद्धिः इति संज्ञा भवति. It might appear completely ruksha, like why am I learning sarvanama sthana samnya, why am I learning sambuddhi samnya, but things will start unfolding very soon, starting from next week. There are phenomenal karyas in the subanta prakaranam associated with sarvanama sthanam, associated with sambuddhi and so on. And in those sutras we are going to repeatedly use the word ugidacham sarvanama sthane dhatoho, or we are going to say engraswat sambuddhehe. So in those sutras we are going to use the word sarvanamassthanam, we are going to use the word sambuddhi, and in those sutras I am not going to spend time on explaining sarvanamassthanam or sambuddhi. I am just going to assume that you know that. Therefore I am spending much more time over here. Sarvanamassthanam तथा च संबुद्धिः, संबुद्धिः इति संज्ञा एकवचनं संबुद्धिः इति सूत्रेण प्रथमा एकवचनस्य सुप्रत्ययः यदा संबोधनस्य संदर्भेण प्रयुज्यते तदा तस्य प्रत्ययस्य संबुद्धिः इति संज्ञा भवति. So now let's look at 2-3 sutras. Nothing new. Whatever I have explained just now is now being taught in form of sutras. So jashasoho shihi iti prathamam sutram. Napumsakat कश्चन प्रश्नः, जस् प्रत्ययः त्रिषु लिङ्गेषु सर्वनामस्थानसंज्ञकः भवति इति वक्तुं योग्यं वा? तादृशं योग्यमस्ति, परन्तु नपुंसकलिङ्गे शी आदेशे कृते एव सर्वनामसंज्ञा इति सूत्रकारेण उक्तम्. अतः तादृशम् अस्माभिः स्मरणे न स्थापितव्यम्. अस्माभिः किं स्थापनीयम् स्मरणे स्थापनीयम् इति चेत् पुल्लिङ्गे स्त्रीलिङ्गे सु औ जस् अम् औट्, नपुंसकलिङ्गे शी इति सर्वनामस्थानसंज्ञकः इत्येव निर्णय इत्येव अस्माकं मनसि भवेत्. सूत्रमस्ति जश्यसोः शिहि, जश्यसोः शिहि नपुंसकाद् अंगादुत्तरयोः जस् शसोः शि इति आदेशः भवति. सो जश्यसोः शिहि नपुंसकात् अंगस्य इति अनुवृत्ति अधिकारः. वेरी सिंपल, नपुंसकात् अंगात् जश्यसोः शिहि, नपुंसकलिङ्गवाचकात् अंगात् विहितस्य जस् प्रत्ययस्य शि शस् प्रत्ययस्य च शि आदेशः भवति. सो एग्जांपल, फल प्लस जस् और फल प्लस शस, तत्र फल प्लस शी इति भवति. This she will now be called sarvanamasthanam in the next sutram. Right now we are only learning that the adesha exists. So phala ityasya shi iti adeshah. Sorry, phala ityasmat vidyasya jas pratyasya no च shas pratyasya shi iti adeshah. Similarly payas sahapi napumsakalinga shabdah. तद नपुंसकलिंगे तत्रापि शी आदेशः भवति.
it is always there, not even a single exception. So yatra yatra napumsakalinga shabdaha vidyate, napumsakalinga shabdanam prakriyasु nityam प्रथमे सोपाने एव जस् प्रत्ययस्य शस् प्रत्ययस्य च शि आदेशः भवति। एतादृशे शि आदेशे कृते तस्य सर्वनाम स्थानम इति संज्ञा विधीयते। That we are going to see in the next sutram. This sutram is not about sarvanama sthanam, it is only about adeshas. In the napumsakalingas, before we define the term sarvanama sthanam, shi iti adeshah katham bhavati iti asmabhi adhyetavyam. That is what we are studying right now. Jas and shas are converted to she. That she is now by a different sutram will be called sarvanama sthanam. We are going to look at that sutram within next 30 seconds. But before that, I am going to start a new pattern in this course starting with today's class. Not necessarily in every class, but in many classes. I am going to add few things on the slide which are little advanced, which are little Shastra Vishaya, and which are presented as the Acharya Chhatra dialogue that we have seen in multiple classes earlier. But those things are completely optional and they are for self-study. I don't expect every student of the class to read those slides. Those who are not fulfilled with what I teach and those who want more, those who want to dive deeper into Vyakarana Shastra, for them these slides are very useful. So there are going to be such slides in today's class, tomorrow's class, next week's class, not necessarily every class, but there will be such slides in many classes going ahead where I am going to explicitly mark the slide as optional self-study. I will not be teaching that slide. I will not be even telling you what is there in that slide. It is completely up to you to decide whether you want to skip or whether you want to read it. Those slides, the material discussed on those slides is not for homework. It is not for exam. It is not a part of our course. It is just additional extra material in case some of you want to dive deeper into Vyakarana Shastra. So there are these two consecutive slides which are optional of self-study. We will completely ignore them and let's now go to the Shi Sarvanama Sthanam. So I'm not skipping the slides because we are running out of time or whatever. I have explicitly marked them as optional self-study because this is an advanced Shastra Vishaya which I don't want everybody to be bothered with. So tatra agrimam sutram shi sarvanama sthanam shi ityetat sarvanama sthana samyam syat. See, this I have to fix. Sarvanama sthana samyam syat. Shi ityetat sarvanama sthana samyam syat. I should write the word sarvanama sthana 20 times. So idam samya sutram अनेन सूत्रेण सर्वनामस्थानम इति संज्ञा दीयते। शी इति सर्वनामस्थानम जश्यसोः शिः इत्यनेन यः शी इति आदेशः दत्तः सः शी आदेशः सर्वनामस्थानम नाम्ना ज्ञायते। फल प्लस जस नो चेत् फल प्लस जस इत्यत्र यः शी आदेशः सः सर्वनामस्थानम सर्वनामस्थान प्रदेशः सर्वनामस्थाने च असंबुद्धौ इत्येतम् आदयः। सो उगितचां सर्वनामस्थाने धातोः सर्वनामस्थाने च असंबुद्धौ इत्येतेषु सूत्रेषु सर्वनामस्थान इति शब्दः प्रयुक्तः अस्ति। तदनन्तरं विद्यमानं सुड नपुंसकस्य, सी द सूत्र very beautifully created. सुड नपुंसकस्य, सुड is सुट्ट plus अनपुंसकस्य. So अनपुंसकस्य विषये सुट्ट जष्ट्वे कृते सुड इति भवति. What is sutta? It is the pratyahara made from su up to the takara of out. Adirantyena saheta. So su, au, jas, out. So that takara is combined with su. How brilliantly this has been constructed. See. So sutta represents first five pratyahas. Su, au, jas, out. That takara is combined with the first one, the su over here. So su plus ta, that's the sutta pratyahara. Kutra अनपुंसकस्य, नपुंसकस्य विषये तु शी इत्यस्य अस्माभिः सर्वनामस्थानम् इति संज्ञा दत्ता। इदानीम् अनपुंसकस्य किमस्ति? इद अनपुंसकस्य विषये सुट्ट इति प्रत्याहारः। सु औ जस् औट् इति प्रत्ययः नपुंसकभिन्नस्य, नपुंसक इत्युक्ते क्लीबम्, अनदर वर्ड क्लीब.
सो अक्लीबस्य इत्युक्ते पुल्लिङ्गस्य स्त्रीलिङ्गस्य. सो पुल्लिङ्गशब्दात् स्त्रीलिङ्गशब्दात् वा विहिताः सु औ जस् अम् औट् एते पञ्चप्रत्ययाः सर्वनामस्थानं नाम्ना ज्ञायन्ते. एक्साम्पल्, विद्वस् इति पुल्लिङ्गः शब्दः, तत्र सु अत्र सु इति सर्वनामस्थानं, भवत् इत्यत्र औट् इति सर्वनामस्थानम्. औट् इस् द लास्ट fifth one, su is the first one. So I have given the examples on both ends. So vidvas plus su atyatra su iti sarvanamasthانam, bhavat plus out ityatra out iti sarvanamasthانam, sarvanamasthana pradeshaः sarvanamasthane च असंबुद्धौ इत्येवम् आदयः. So that completes the sarvanamasthانam, two sutras, and one last sutram, and then we will conclude. Ekavachanam sambuddhihi. Again, the sutra is taught, I mean the meaning is taught, we just have to see the sutra. So sambodhane prathamayaha ekavachanam sambuddhi samnyam syat. So this is again a samnya sutram. Sambuddhiti samnya diyate. Ekvachanam sambuddhihi प्रथमायाः इति तत्र अनुवृत्तिरूपेण स्वीक्रियते. संबोधने इति अपि अनुवृत्तिरूपेण स्वीक्रियते. संबोधने प्रथमायाः एकवचनं संबुद्धिः. सो संबोधनार्थं प्रयुक्तः प्रथमैकवचनस्य सुप्रत्ययः संबुद्धि सम्यकः भवति. राम प्लस सु इत्यत्र संबोधनस्य एकवचनं विशेषरूपेण मया लिखितमस्ति. केवलं सु इति वदामः चेत् प्रथमा उत संबोधनम् इति संशयः तत्र उत्पद्येत. अतः प्रथमा एकवचनं नास्ति, संबोधने एकवचनमस्ति इति विशेषरूपेण लिखितमस्ति. राम प्लस सु इत्यत्र सु इति संबुद्धिसम्यकः प्रत्ययः. एङ् ह्रस्वात् संबुद्धे इत्यादिषु सूत्रेषु संबुद्धि इति शब्दस्य प्रयोगः कृतः अस्ति. इदानीम् एकवारं दलकृत्यं प्रदर्शयामि. विशेषरूपेण दलकृत्यम् इति न, परन्तु तत्र अस्य सूत्रस्य अर्थः भिन्नैः प्रकारैः अत्र मया उच्यते. पश्यन्तु, वाट् डस् दिस् सूत्र से? केवलं संबोधनवाचकस्य एव सुप्रत्ययस्य संबुद्धिः संज्ञा भवति, प्रथमायाः सुप्रत्ययस्य न. So what is the सूत्रार्थ? संबोधने संबोधनवाचकस्य प्रथम संबोधनवाचकस्य इत्युक्ते संबोधनार्थे प्रयुक्तस्य प्रथमैकवचनस्य सुप्रत्ययस्य संबुद्धि संज्ञा भवति. केवलं संबोधनवाचकस्य केवलं ओन्ली प्रथमा अस्ति इत्युक्ते प्रातिपदिकार्थे या प्रथमा प्रयुज्यते, द वन दैट इज यूज्ड जस्ट टू इंडिकेट द नेम, रामः आगच्छति, तत्र विद्यमानः रामः सः यः प्रथमायाः सुप्रत्ययः तत्र तस्य संबुद्धि संज्ञा न भवति. So what do we say? केवलं संबोधनवाचकस्य एव सुप्रत्ययस्य संबुद्धि संज्ञा भवति, संबोधन भिन्न प्रथमायाः सुप्रत्ययस्य संबुद्धि संज्ञा न भवति. Let us pick this eva word and put it somewhere else. संबोधनवाचकस्य केवलं सुप्रत्ययस्य एव संबुद्धि संज्ञा भवति, औप्रत्ययस्य जस् प्रत्ययस्य न. संबोधनार्थं तु त्रयः अपि प्रत्ययः, हे राम, हे रामौ, हे रामाः, त्रयः अपि प्रत्ययः सम्भवन्ति, परन्तु तत्रापि केवलं सुप्रत्ययस्य संबुद्धि संज्ञा भवति, औप्रत्ययस्य न, जस् प्रत्ययस्य न. And let's put that eva somewhere else. संबोधनवाचकस्य सु इति केवलं प्रत्ययस्य एव संबुद्धि संज्ञा भवति, प्रत्ययान्तस्य न. So Ramah is not the sambuddhi. Rama plus su, that su used for sambodhana ekvachanam is a sambuddhi. So that su is called sambuddhi. The sutram is ekavachanam sambuddhi. अनेन प्रकारेण अत्र अद्यतनः पाठः समाप्तः. So what we learned? We have not learned a single sutram in the actual prakriya except probably for just soho shihi, where in the Napumsakalinga prakriya jas and shas are converted to shi, but we have established a fundamental background, say on which the entire 9 remaining classes are going to be based on. So we talked about the pratipatika adhikaraha, nyap pratipatika. We talked about the supratyayas, the sutram that gives those supratyayas. We talked about their grouping in 3 called vibhaktis by the sutra vibhaktischa. Then we talked about further grouping into ekavachana, dvivachana, bahuvachana by supaha. We learned when dvivachana and bahuvachana is to be used. We learned when dvivachana and ekavachana is to be used. We learned when bahuvachana is to be used. And for the vibhaktis, when is prathama, dvitiya, tritiya, chaturthi to be used, we will learn that in the next module of Karaka Prakaranam. After that, so that was part 1 of today's class. After that, we started talking about specific samnyas of the supratyas. Only 2 samnyas we have seen. One is Sarvanama Sthana Samnya.
सो अत्रापि मुद्रणदोषः अस्ति. लेट् मी फिक्स् इट् रैट् अवे. सो सर्वनाम स्थान संज्ञा. सो शी सर्वनामस्थानम् इत्यनेन नपुंसकलिङ्गस्य विषये शी इत्यस्य सर्वनामस्थानसंज्ञा, सुडनपुंसकस्य इत्यनेन सु औजस् अम् औट् इत्येतेषां पुल्लिङ्गनपुंसकलिङ्गयोः सर्वनामस्थानसंज्ञा. And we, in the light of that, in order to understand what is she, we talked about Jasya Soho Shihi Sutram. And finally, we talked about the Sambuddhi Samnya by Ekvachanam Sambuddhihi. Let me repeat this. Classes in the Subanta Prakaranam are going to be longer, at least 90 to 100 minutes. They are going to be overloaded. You cannot understand everything in one sitting, howsoever smart you are. Please do not take this lightly. You must watch all the recordings. I am not asking because I want views on the YouTube. I am asking because I want you to know, have proper view of the Subanta Prakaranam. So please watch these classes twice, thrice. Extremely complex concepts are being taught, and they have to combine everything in 10 classes. So things are going to go little faster. Any question on material that is discussed so far? Ratnakar Mahoday. Sorry, Acharya. Very No, no, is that? It might be weird, but in fact, Sudanapansakasya, Sudanapansakasya has got Sarvanama Sthana Sangya. Similarly, She Sarvanama Sthanam. I think probably these two would have been combined and given a sutra. So see, 1142 and 1142, 1143, they are sequential, right? So it is a same prakaranam, he just lists next to each other. Now in Sudha Napumsakasya, there is a Napumsakasya word. Therefore, you cannot combine it in the previous sutram, because the previous sutram, she is for Napumsaka. So first he talks about the Napumsaka, and then he gives the samnya for non-Napumsaka. So he has to keep two different sutras. And with all this regards, we are lucky that we have a guru. But if there was no guru, if one has to learn this, he has to study the entire Astadhyayi and then start applying the sutras. He has to correlate the sutras and then to arrive at some place. Thus, he has to do the prakriya and all. Is that so? That is sad and that is correct. So we have books like Siddhanta Kaumudi, Laghu Siddhanta Kaumudi, which will follow a prakriya order. So if you study Siddhanta Kaumudi and Laghu Siddhanta Kaumudi, you might be able to go closer to this. But again, those books have their own weird shortfalls that I have noticed. Therefore, I thought I'll give this specific sequence. If you follow this, it will be extremely smooth for you to understand Subanta Prakaranam or in general. When I looked at, with all regards, when I looked at Siddhanta Kaumudi or Laghu Siddhanta Kaumudi, with all their greatness, but still, I feel that there are some lacuna in this thing. I don't know why I feel that, but I just gone through like a scan. That's okay. I think these books are, for example, I learned using Siddhanta Kaumudi and Kashika both, so I should not be saying the lacunas in them. And whatever I know is because of these books, right? So it's just that there might be some material which might not be suitable for the era that we have today. That's all that I can say. When these books were written, they were extremely popular, and the education system was such that whatever was written in these books was perfectly fitting that style of education. Probably the education system has changed, and therefore these books, we find lacunas in them. I wouldn't say there were similar lacunas when the books were written in that academic system, right? Okay, right. Thanks so much. Anyway, somebody mentioned there was a typing mistake. Thank you very much. I must write. When my son makes a mistake, I make him write additions and subtraction 20 times. So I have to write Sarvanama Sthanam 50 times now. Purnima ji, you have a question? आं महोदय नमस्कारः तत्र शीप् आदेशः सर्वदा न भवति इति मन्ये कुत्र भवति इति तत् क्लास् क्वश्चन् अस्ति वा न जानामि शी आदेशः नपुंसक मया उक्तं किल नपुंसके सर्वत्र शी आदेशः भवति तत्र स्लैड् मध्ये लिखितमस्ति किल विल् गो टु दट् स्लैड् सो अत्र लिखितमस्ति वेर् इस् दट् शशिः नपुंसकनिशब्दानां प्रक्रियासु नित्यं प्रथमे सोपाने एव जश्च प्रत्युषि आदेशः भवति so as soon as you are given a napumsaka word like vari plus jasa first step you say vari plus she
Clear? सर्वेषां नपुंसकशब्दानां हाँ, कुत्र भवति? 100% Napumsakalinga words there in the first sopana, you get just and shus getting converted to she. आ, Clear? There might be one or two exceptions here and there. I mean, I'm not saying 100 means there might be some remote words which I'm not able to recollect. But for now, what you can assume is in most of the words that you will come across, just and shus will get converted to she. आ, Clear? अतः नि Good. Good. फलानि इति श्रूयते। So phalani ityatra. Why are you hearing that e at the end? It is आ, e of she. Shakara संज्ञकः अस्ति तस्य संज्ञा भवति निर्गच्छति ई इति अवशिष्यते सो फलानि वारीणि जगन्ति पयांसि सर्वत्र इकार अस्ति किल अन्ते आ, that e is from धन्यवादः। just and shus that she clear. आम्। Now there are words like panchan or shasha or say so if you have panchan. So panchan prathama bahuvachanam is pancha. Shasha prathama bahuvachanam is shad and so on. But these are called alinga shabdaha or sarveshu lingeshu samanani rupani. So they cannot be separately classified as napumsakalingas as such. So if you are able to classify a word separately as an apumsakalinga, the jas and shas will have shi adesha. In cases like panchan or shash, you will not have shi adesha because they are not separately classifiable as nipumsakalinga. Sarvalinga kaha alinga kaha va ite shabdaha. But even in the normal like saha taute and so on, what is the napumsakalinga form? Tat te tani. Correct? Adah amu amuni. Everywhere there is a shi adesha. Any further questions? No further questions? Samapayamaha. Somebody is in Trilingakaha, no chet Alingakaha. What happens in Shat and Panchan is that there is a look of that pratyaya. So you can do Shri Adesha and then you can do Luka. Or you can say I'll do Luka and then there is no need of Shri Adesha. So these cases you keep aside. But otherwise, if you are going to treat a word as a Napumsakalinga different than Pullinga and Strilinga, then you will do Shri Adesha. And again, there might be anytime you say so anytime you say something is applicable for 100% of the words, there will always be something that comes as an exception. So I don't claim I know every sutra and every word in details. So maybe there is something, but that we will not need in our course at all. So as far as our course is concerned, just and shas are converted to she, except for those words like pancha and shas, which are not specific to napumsakalingans. Astu, samapayamaha. The good news is there is no homework today. अष्टाध्यै जगन्माता यस्य चित्तात् समुत्थिता वेदानामुपकाराय तस्मै पाणिनये नमः शब्दब्रह्म समाराध्य कृतवान्यो विलक्षणं सर्वाश्चर्यमिदं शास्त्रं तस्मै पाणिनये नमः येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः